सुप्रभातम्। अवधानसंगमस्य चतुर्थदिनस्य प्रथमसत्रमिदं चर्चात्मकं भवति। चर्चायां महान्तः पण्डिताः उपविशन्ति, चर्चां च कुर्वन्ति। अस्य सत्रस्य सञ्चालकाः भवन्ति अस्माकम् अद्वैतवेदान्तविभागस्य आचार्याः आचार्य सतीशमहोदयाः। तान् सम्प्रार्थे अस्य चर्चासत्रस्य सञ्चालनं कुर्वन्तु इति आचार्याः के सतीश महोदयाः। नमो नमः। नमाम्यभोगि परिवारसम्पदं निरस्तभूतिमनुमार्धविग्रहम् अनुग्रमुन्मृदितकाललाञ्छनं विना विनायकम् अपूर्वशङ्करम्। नमस्सदसे दिनत्रय व्यापिन्याः अस्याः संगोष्ठ्याः अथवा अस्य समवायस्य अस्य समन्वयस्य एकः महत्त्वपूर्णः घट्टः अयम् इति वक्तुं शक्यते, यत्र अवधानविषये चर्चां कृत्वा भविष्यत् निर्णयः करणीयः अस्ति। दिनत्रयम् अवधानं बहुधा अस्माभिः दृष्टम् अवगतं च, किन्तु अग्रे किम् इति विषये अवश्यमेव चर्चनीयः अंशः अस्ति। अतः महत्त्वपूर्णे अस्मिन् चर्चासत्रे अहं विशेषतः अस्माकं तत्र पैनलिस्ट्स् ये भवन्ति तान् सर्वान् आह्वातुं इच्छामि। तत्र आदौ अस्माकं विश्वविद्यालयस्य मान्याः कुलपतयः प्रोफेसर् GSR कृष्णमूर्तिमहोदयाः, तान् अहं सम्प्रार्थये वेदिकामागत्य वेदिकाम् अलङ्कुर्वन्तु इति। एवमेव अस्य विश्वविद्यालयस्यैव आचार्याः इदानीं श्रीवेङ्कटेश्वर वैदिकविश्वविद्यालयस्य कुलपतयः अवश्यं सर्वेषां नाम अहं वाचयामि। सर्वे मिलित्वैव आगच्छन्तु। प्रोफेसर् राणी सदाशिवमूर्तिमहोदयाः एवं प्रोफेसर् के रामसूर्यनारायणमहोदयः अस्माकं गुरवः, सर्वेषां गुरुकल्पाः एते सन्ति। एवमेव प्रोफेसर् सम्पदानन्दमिश्रमहोदयाः अत्यन्तं तत्र दार्शनिकाः साहित्यिकाश्च उभयमेलनं यत्र भवति तादृशाः एते सन्ति। तान् अपि अहम् अत्र आगत्य मञ्चम् अलङ्कर्तुं सप्रश्रयम् अभ्यर्थये। परस्परं चर्चा भवति, किञ्चित् एवम् अहं किञ्चित् आदौ निवेदयामि। एकेन प्रारम्भः, अनन्तरं मध्ये चर्चा इति एवं क्रमः। पुनः सर्वेषाम् अहं स्वागतं व्याहरामि। वयं प्रायः सर्वे एतैः सुपरिचिताः एव। अस्माकं कुलपतयः, अस्माकं पूर्वतनसङ्कायप्रमुखाः, अस्माकं गुरवः अत्रत्याः एव। अतः एतेषां परिचयः सर्वेषां प्रायः अधिकः वर्तते। अतः आदौ अहं सम्पदानन्दमिश्रमहोदयान् सम्प्रार्थये आदौ अस्याः अवधानकलायाः भविष्यत् कीदृशी स्यात्, अस्य कीदृशविकासः इदानीं चिकीर्षितः,
कीदृशी प्रकल्पना अग्रे भवितुमर्हति इत्यादि विषये किञ्चित् तत्र भवदीयम् अभिप्रायं स्फोरयन्तु। अतः परं सर्वेषां पुनः चर्चा तत्र भविष्यति इति तत्र भवन्तमेव अहम् आदौ निवेदये। नमः सभाभ्यः सभापतिभ्यश्च सर्वेषां कृते पुनः स्वागतम् अन्तिमे दिने अवधानसङ्गमस्य। आदौ किञ्चित् भगवन्तं सम्प्रार्थ्य अहं मम विचारं प्रकटयामि। वन्दे देवमुमापते सुरगुरुं वन्दे जगत्कारणम् वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिम् वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियम् वन्दे भक्तजनाश्रयं च वरदम् वन्दे शिवं शङ्करम् वन्दे शिवं शङ्करम्। स्वामी विवेकानन्देन कदाचित् एतद् उक्तमासीत्, भगवतः श्रीकृष्णस्य वंशीवादनं बहु श्रुतं। तत् श्रुत्वा वयम् आनन्दम् अनुभवामः, सुखिनः भवामः, किन्तु यद् अपेक्षते तदिदानीं न श्रीकृष्णस्य वंशीवादनम् अपि तु भगवतः महादेवस्य शिवस्य ताण्डवम् इति। जीवने तत् सक्रियता अपेक्षते। ताण्डव इति श्रवणे यः भावः उत्पद्यते तादृशः सक्रियता अस्माभिः अपेक्षते। न केवलं वंशीवादनं श्रुत्वा आनन्दम् अनुभवामः। जगतः उपभोगं कुर्म, सुखिनः स्याम। तादृशी सक्रियता सर्वविधक्षेत्रे, जीवने सर्वविधक्षेत्रे, विशिष्य इदानीं शिक्षाक्षेत्रे, अध्ययनक्षेत्रे, अध्यापनक्षेत्रे, अस्माकं संस्कृतिसंरक्षणक्षेत्रे एतादृशः प्रयासः, सक्रियप्रयासः, न तु निष्क्रियप्रयासः। इदानीं व्यक्तिगतरूपेण बहवः बहु किमपि कुर्वन्ति। स्वकीयप्रयासेन, स्वचेष्टया संस्कृतस्य प्रचारप्रसाराय, संस्कृतेः प्रचारप्रसाराय, संस्कृतेः संरक्षणाय व्यक्तिगतरूपेण बहवः बहुधा बहुप्रकारेण विविधप्रकारकाः प्रयासाः बहुभिः विधीयन्ते। किन्तु इदानीं समयः सम्मिल्य तादृशानां व्यक्तिगतप्रयासानां सम्मेलनं सम्मिल्य वयं समन्वयात्मकदृष्ट्या यत् साधयाम तस्य फलं भिन्नं भवति। तादृशी समन्वयदृष्टि नास्तीति न कथयामि, किन्तु तीव्रतया यथा भवेत् तथा तीव्र समन्वयदृष्टि तस्याः अभावः वर्तते इति जागरूकतया वयम् एतत् कार्य सम्पादने सक्षमाः भवेम इति मम स्वकीयः अभिलाषः। कोलाबरेशन्, हार्मोनियस् कोलाबरेशन्, अन्यथा कार्यम् अग्रे न गमिष्यते। अवधानम् अधिकृत्य मम 20 वर्षेभ्यः पूर्वमेव अवधानेन सह मम सम्बन्धः जातः। यदा अहं छात्रः आसम् तदानीम् आश्चर्यचकितः भवामि स्म, कथं
एतादृशं कार्यं सम्पाद्यते। इदानीमपि बहवः ये प्रथमवारम् अवधानं पश्यन्ति तदानीम् आश्चर्यचकिताः भवन्ति कथं भवति इति। एकस्य ग्रहणसामर्थ्यं, धारणसामर्थ्यं, पुनश्च स्मरणसामर्थ्यं, प्रवचनसामर्थ्यं, बहुविध सामर्थ्ययुक्तः कोऽपि कथं भवितुम् अर्हति। कार्पोरेट् भाषायां मल्टिटास्किङ्ग् इति वदन्ति, तदधिकृत्य अपि बहु कार्याणि बहिः प्रचलन्ति। किन्तु एतत् अवधानं मल्टिटास्किङ्ग् नास्ति। मल्टिटास्किङ्ग् इति मेकानिकल् भवति, रोबोट् वत् भवति, तत्र जागरूकता नास्ति। अवधान is possible in a higher state of consciousness, in a higher state of mind. मनसः उच्चतम सत्तायाम् उच्चतम स्थितौ एव अवधानं सम्भवति, तदर्थं साधना अपेक्षते। एतादृश साधकाः भवन्ति ये अवधानेन साधनां विना, तपस्यां विना एतस्य अभिव्यक्तिं कर्तुं न कोऽपि समर्थः भवति, तत् सत्यं। किन्तु इदानीम् अवधानस्य दशां दिशाम् एतत् सर्वम् अधिकृत्य विचारं कुर्मश्चेत् तत्र केचन एव साधकाः स्वकीयप्रयासेन इमां कलां संरक्षन्ति। तत् केवलम् अवधानी परिवारेषु अथवा केवलं संस्कृतपरिवारेषु एवं व्यापकदृष्ट्या पश्यामः चेत् आन्ध्रदेशे, कर्णाटकदेशे केचन तत्र अवधानिनः अवधानं कुर्वन्ति। भारतवर्षेपि अन्यत्र प्रान्तेषु अवधानविषये प्रायः सर्वे अनभिज्ञाः, संस्कृतज्ञाः अपि अनभिज्ञाः। संस्कृतपरिवारेषु अपि अवधानविषये यदा कदाचित् चर्चां कुर्मः तत्रापि नेत्रे विस्फाल्य पश्यन्ति किमिति अवधानं, वयं न जानीमः। पुनश्च यदि अष्टावधानं शतावधानम् इति नाम उच्चारणं क्रियते, आम् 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 श्रुतमेव, किन्तु न दृष्टं। समग्रे भारतवर्षे अवधानस्य इदानीम् एतादृशी दशा सर्वत्र अस्य प्रचारः प्रसारः अपेक्षते, किन्तु न भवति एव। इमां स्थितिं मनसि निधाय इदानीं चर्चाविषयः यः अवधानस्य दशां दिशां च निर्णयामः। सर्वकारपक्षतः कीदृशं सौविध्यं वर्तते, कीदृशः प्रकल्पः वर्तते, कीदृशी तत्र सहायता भवितुम् अर्हति, अयमपि विषयः अस्मिन् सत्रे चर्चायाः। कीदृशं प्रस्तावं वयं सर्वकारस्य कृते कर्तुं शक्नुमः, कानि कानि कार्याणि अपेक्षन्ते व्यावहारिकदृष्ट्या। शिक्षाक्षेत्रे भवतु अस्मिन् विषये क्रमशः वयं चर्चां कुर्मः। अहम् इदानीं किञ्चित् वच्मि, पुनः एते अपि सर्वे वदिष्यन्ति, पुनः एवं रौण्ड् रूपेण प्रथमवारं प्रथमचक्रं, द्वितीयचक्रम् एवं चक्राकारेण वयम् एतस्मिन् विषये चर्चां कुर्मः इति मम प्रस्तावना अस्मिन् विषये। धन्यवादः। तत्र भवद्भिः अवधानस्य दशा दिशा विषये चिन्तनीयम् इति उक्तम्। अवधानस्य विषये मस्तिष्कस्य कीदृशः विकासः साधना पक्षतः भवति इत्यादिकं निरूपितं। मम एकः तत्र प्रश्नः अस्ति। इदानीम् एतादृशी कला समग्रसंस्कृतप्रपञ्चे अत्यन्तं विरलाः एव एतादृश्यः कलाः ज्ञाताः सन्ति इति कृत्वा तत्र प्रचाराय कीदृश तत्र प्रयासाः करणीयाः। एवं वस्तुतः एतादृशी कला यदि छात्राणाम् अध्येतॄणाम् इंट्रोड्यूस् क्रियते, तेषां कृते यदि तस्य विनियोगः अथवा आयोजनं क्रियते, तर्हि कथम् उपयोगः स्यात्, हाउ इट कैन बी इंट्रोड्यूस्ड टू द संस्कृत लर्नर्स इति विषये अग्रे भवन्तः सूर्यनारायण महोदयाः एव तेषाम् आरम्भात् पूर्वम् अहं किञ्चित् वक्तुकामः अस्मि। तत्र
यद्यपि ज्येष्ठाः पृष्टाः भवद्भिः तथापि तावत् तेषां पृष्ठभागे विद्यमानाः वयं तावत् किञ्चित् वक्तुकामः स्मः। तत्र छात्राः कथं तत्र शिक्षणीयाः इति अंशात् पूर्वम् अस्माभिः तत्र प्रायशः दिनत्रयात् नानाविध अवधानानां परिचयः क्रियते। अयम् अत्युत्तमः कार्यक्रमः। यदि कर्तुं शक्यते तद् अस्माकं तत्र राष्ट्रीयसंस्कृतविश्वविद्यालयेन एव कर्तुं शक्यते। तत्र अतः अत्र बहुविधवैशिष्ट्यमस्ति इति कारणात् क्रियते इति अभिनन्दनविषयः, तत्र अभिवन्दनविषयश्च। परन्तु अत्र प्रथमम् अवधानकला नाम का इति तत्र तैः तत्र केचन प्रश्नाः प्रतिपादिताः, नाम उत्तररूपेण यद्यपि प्रतिपादिताः ते सर्वेपि प्रश्नाः एव। अतः अवधानकला नाम का केवलम् आन्ध्रकर्णाटयोरेव तत्र प्रसिद्धकला वा, पूर्वकाले संस्कृते अस्ति वा न वा, अवधानशब्दं तत्र कथं वा वयम् अवगन्तुं शक्नुमः, तस्य शब्दस्य प्रयोगः कदा अस्ति, कुत्र अस्ति, एतादृक्विषयाः अपि संक्षेपेण उक्त्वा अनन्तरं तत्र अंशत्रयम् आवश्यकम् अत्र शिक्षणविषयेपि सूचनं दातुं। तत्र प्रथमः विषयः भवति अवधानकलायाः तत्र प्रस्तावः कुत्र कुत्र वर्तते इति। द्वितीयं तावत् तत्र अवधानकलायां तावत् विद्यमानाः अंशाः, तत्र नैकविधावधानानि सन्ति। यद्यपि नैकविधानि अवधानानि सन्ति तत्रापि तावत् तत्र काव्यप्रपञ्चे अवधानकलायाः अंशाः कीदृशाः सन्ति इति। अनन्तरं तत्र तत् शिक्षणकौशल अभिवृद्ध्यर्थं तत्र तथैव कौशल अभिवृद्ध्यर्थं शिक्षणकौशलस्य अभिवृद्ध्यर्थं च कीदृक् प्रयत्नाः करणीयाः इति तावत् भागत्रयं स्वीकृत्य यदि वयं तत्र प्रविशामः अस्मिन् अंशे, तदानीं मार्गः सुगमः भवति। तेषामपि अस्माकमपि किमपि उक्तम् अस्माभिः इति चिन्तयितुं शक्यते। अतस्तावत् अनया दृष्ट्या भवद्भिः तत्र अग्रे चालयितुं शक्यते। तत्र भवदीः एव अभिप्रायः आरभ्यताम् इति ज्येष्ठानामेव सत्यं किन्तु विषयः आरब्धः इति कृत्वा किञ्चित् अग्रे सारयन्तु, अनन्तरं पुनः भविष्यति इति। ज्येष्ठानाम् अनुमतिः स्वीक्रियते। प्रथमं तावत् ब्रह्मेन्द्रवन्दित पदाम्बुजशङ्खपाणि श्रीमत्सुदर्शन सुशोभित दिव्यहस्त कारुण्यसागर मनोज्ञ सुपुण्यमूर्ति श्रीवेङ्कटेश मम देहि करावलम्बं श्रीवेङ्कटेश मम देहि करावलम्बम्। सभाये नमः। ज्येष्ठाः अत्र वेदिकायाः उपरि विद्यमानाः अस्माकं सर्वेषामपि गुरवः, तथैव आन्ध्रदेशे नैक अवधानिनः ये वर्तन्ते तेषां सर्वेषामपि गुरवः एते। तत्र आचार्याः सूर्यनारायणमहाभागाः, तेषां तावत् तत्र प्रणतिततयः समर्प्यन्ते। एवमेव अस्माकम् अग्रजाः ज्येष्ठाः राष्ट्रीयसंस्कृतविश्वविद्यालयस्य कुलपतयः मार्गदर्शकाः तत्र श्रीमन्तः आचार्य गुळ्ळपल्ली तत्र कृष्णमूर्तिमहाभागाः तत्र ते वर्तन्ते। पूर्वं विद्यापीठकालिदासाः, इदं विश्वस्यैव आधुनिककविताविश्वस्यापि कालिदासाः, अतः तेभ्यः प्रणामाः। एवमेव सम्पदा च आनन्देन च विराजमानाः सम्पदानन्दमिश्राः, तत्र एतयोः द्वयोः मिश्रत्वं तत्र तेषु वर्तते इति कारणात्। तथैव मिश्रशब्दः तत्र सीनियर् तत्र छात्रः अथवा सीनियर् शिष्यः यः वर्तते सः तावत् मिश्रशब्देन व्यवह्रियते इति, आर्यमिश्राः इति मिश्रशब्देन च। अतः तावत् तत्र सम्पदा कीदृशी सम्पत् इति चेत् विद्यासम्पत्, कीदृशी सम्पत् इति चेत् काव्यसम्पत्, तादृक् सम्पदा तावत् विराजमानाः तेभ्यः अपि प्रणामाः। तत्र लोकविश्रुताः ते। अतः अत्र एवं यथा इतः पूर्वं मया प्रस्तावः कृतः अंशत्रयस्य चर्चा भवेत् अत्र इति तावत्। प्रथमः अंशः भवेत् तत्र अवधानविद्या केवलम् आन्ध्रदेशपरिमिता वा उत
तत्र यावति भारते देशे सर्वत्रापि पूर्वम् आसीत् वा इदानीमेव तत्र वर्धमाना अस्ति वा इयं कला कलाशब्दस्य वर्तते कः नाम ब्रह्माण्डमपि लाति तत्र आकर्षणं करोति इति कला का सा सरस्वतीं विना का वा आकर्ष्टुं शक्नोति तत्र ब्रह्माण्डम् अतस्तावत् कला नाम सरस्वतीस्वरूपम् इति तावत् वर्तते अतः अवधानविद्या इति कथयामः अवधानकला इत्यपि कथयामः विद्यारूपेण वा कलारूपेण वा सरस्वतीस्वरूपमेव तत् अतः तादृश्याः कलायाः तावत् तत्र मूलं कुत्र अस्ति इति चेत् तत्र अहं चिन्तयामि भोजप्रबन्धे तत्र अवधानशब्दस्य प्रचुरप्रयोगः काव्यालङ्कारसूत्रवृत्तौ तावत् वामनेन कृतं तथैव चित्तैकाग्रम् अवधानम् इति तावत् तेन उक्तं चित्तैकाग्रस्य विवरणं दत्तम् अग्रे वयं ज्ञातुं शक्नुमः ज्येष्ठेभ्यः अतः बाह्य इन्द्रियवृत्तयः याः सन्ति ताभ्यः तत्र इन्द्रियाणां निवर्तनं ततः परं मनसः निवर्तनं ततः परं मनसः एकाग्रलक्ष्यनिक्षेपणम् एतत्त्रयं चित्तैकाग्रशब्देन क्रियते अतः स्वीक्रियते अतः एवं चित्तैकाग्रम् अवधानमिति तत्र काव्यालङ्कारसूत्रवृत्तिगतविषयः परन्तु अवधान तत्र प्रयोगाः उदाहरणानि कुत्र सन्ति इति चेत् तत्र साधारणतया अवधानकलायां तत्र समस्यापूर्णमिति वर्णनमिति तथैव दत्तपदी इति तत्र एवं रीत्या नानाप्रकाराः वर्तन्ते अतः एतेषु भोजप्रबन्धादिषु तत्र भोजप्रबन्धे हुताशनश्चन्दनपङ्कशीतलः इति तावत् समस्या दत्ता तस्य पूर्णं तया पतिंवरास सुतं पतन्तं प्रशमीक्ष्य पावके अनन्तरं किमपि अस्ति अतः तादृक् प्रयोगः तस्याः उत्सङ्गे पत्युः शिरः वर्तते अग्रे तत्र बालः तत्र अग्निं प्रति गच्छन्नस्ति तदानीं तावत् यदि एषा तत्र पुत्रस्य तावत् शिशोः ग्रहणार्थं गच्छति चेत् तत्र पत्युः तावत् निद्राभङ्गः भवति परन्तु सः रक्षणीयः इति अग्निं प्रार्थितवती सा तदानीं तावत् हुताशनश्चन्दनपङ्कशीतलः इति तावत् सा पूर्णं कृतवती तादृक् प्रयोगाः नैके सन्ति तत्र तेषां विषये चर्चा भविष्यति अतः प्रथमः अंशः एवं तत्र अवधानकला नाम तस्य आरम्भः कुत्र इति वेदेष्वपि अवधानप्रयोगः वर्तते कथमस्ति अवधानप्रक्रिया अस्ति कथमस्ति इति चेत् जटा माला रेखा घन इत्यादि प्रयोगाः ये वर्तन्ते ते सर्वेपि अवधानांशाः एव भवन्ति अतस्तावत् एवं रीत्या वेदकालः इति अहं न वदामि यतः तत्र मम अभिप्रायः वेदस्य कालविषये अन्यः अस्ति अतस्तावत् तत्र वेदेभ्यः आरभ्य तावत् अवधानप्रयोगः अवधानप्रक्रियायाः आचरणम् अस्ति इत्येव द्वितीयः अंशः तत्र अस्माभिः कथं तत्र अवधानकलावृद्ध्यर्थं तत्र अवधानकलाविषये के अंशाः अन्तर्भवन्ति इति तावत् कतिविधानि अवधानानि सन्ति तत्र अवधानकलायां के अंशाः अन्तर्भवन्ति इति द्वितीयः अंशः तृतीयः अंशः वर्तते तत्र कौशल अभिवृद्ध्यर्थं तथैव अस्माकमपि शिक्षणकौशलवृद्ध्यर्थमपि शिक्षकाणामपि शिक्षणमपेक्षितम् इदानीं न तु केवलं छात्राणां यतः अत्यन्तप्राचीना विद्या तत्र नूतनतया तत्र पाठ्यक्रमेषु योजयितुं शक्या अतस्तावत् तत्र शिक्षणविधिरपि तत्र भवेत् तदर्थं शिक्षकाणां शिक्षणार्थमपि बिन्दवः सम्पादनीयाः इति तत्र अयं तृतीयः अंशः अत्र एतेषु अंशेषु दृष्टिः भवेत् इति तत्र संक्षेपेण अहं सविनयं निवेदयामि धन्यवादाः यथा आचार्यैः इदानीं निरूपितं अवधानकला वेदेभ्यः एव तत्र समुद्गता इति अवगम्यते प्रायः अवधानी इति शब्दः क्रमपाठिनां कृते अत्र आन्ध्रदेशे प्रसिद्धः वर्तते यः वेदस्य संहिता अध्ययनानन्तरं पद अध्ययनानन्तरं
क्रम अध्ययनं करोति सः समग्रमपि वेदस्थानि सर्वाणि पदानि तस्य अवधानं सर्वेषु वैदिकपदेषु समकाले भवितुमर्हति इति दृष्ट्या कदाचित् अवधानी इति प्रयोगः कृतः। अतः वेदकालादपि अवधान प्रसारः तत्र प्रसिद्धिः अस्ति, किन्तु इदानीं तु सा प्रसिद्धिः अन्यादृशी वर्तते। तत्र मम इदानीं प्रश्नः, इदानीं या अवधानकला प्रसिद्धा तत्र दत्तपदी इत्यादिरीत्या समस्यापूरणम् इत्यादिरीत्या काचन एकं तत्र फार्म् तत्र वर्तते, एकं फ्रेम् कृतमस्ति। एतादृश फ्रेमिङ्ग् निर्माणे किं कारणं स्यात् आचार्य? करिकलभकुम्भस्तनुनता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्तान्नः पुरमथितुराहो पुरुषिका दृशाद्राघेयस्या दरदलितनीलोत्पलरुचा दवीयांसं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः। सर्वेभ्यः नमांसि। एते महानुभावाः आगताः अवधानिनः भवन्ति, सुप्रसिद्धाः भवन्ति। महाभारतस्य टीटीडी मध्ये यद् महाभारतम् आन्ध्रीकृतं वर्तते, नाम व्याख्यातं वर्तते, तत्रापि तेषां भागस्वाम्यं वर्तते, भागं गृहीतवन्तः। तत्रापि आकाशवाणी मध्ये ते डैरेक्टर् रूपेण बहुकालं कार्यं कृतवन्तः इति जानामि। एवं भुवनविजयादि सभासु ते भागं गृहीतवन्तः। अतः स आन्ध्रदेशे एव न सर्वत्रापि साहित्यलोके एते सुप्रसिद्धाः भवन्ति। अतः तेषाम् अहं यद्यपि इतः पूर्वं मया उक्तं मया मदीयं विद्यापीठे, तथा न अहं विद्यापीठीयः इति कृत्वा एतेषां तत्पक्षतः स्वागतम् अहं हार्दं स्वागतं वदामि। श्रीमती कभ्यः एतेभ्यः पुनः स्वागतम्। यतः श्रेयांसि प्रतिपद्नाति पूज्य पूजा व्यतिक्रमः इत्युच्यते, अतः तान् आदौ प्रणम्य एवम् अत्र विद्यन्ते महान्तः विद्वांसः सर्वेपि इति अस्माकं कुलपतयः वर्तन्ते। इतः पूर्वमेव तैः इतः पूर्वतनसत्रेषु अवधानविषये अतिमधुरतया तस्य अवधानशब्दः कुत्र वर्तते, तस्य अर्थः कः, एवं योगस्य योगाभ्यासस्य नाम तत्र योगाङ्गानि वर्तन्ते, तेषां मध्ये धारणा इत्यादिकं वर्तते, तस्य एवं साहित्य अवधानस्य एवं बहुविधानि अवधानानि वर्तन्ते, तेषां मध्ये विश्लेषणम् अपि तैः महत् कृतं। यत् श्रुत्वा एतेषां सविधि यद्यपि एतत् मम भाग्यं वर्तते, एते सर्वदा मामेव गुरवः इति वदन्ति। वस्तुतः गुरुः इति वा टीचर् इति वा यत्किञ्चित् वदन्तु, तत् सत्यमेव, परन्तु तेषां प्रतिभा सा असाधारणी प्रतिभा वर्तते, बहुमुखप्रज्ञा वर्तते। यद्यपि अहम् इतः पूर्वं मया उक्तम्, अहं यद्यपि एतदपेक्षया प्रांशुः भवामि, एते वामनाः भवन्ति मदपेक्षया, परन्तु दैहिकप्रांशुत्वं दैहिकवामनत्वम् एतत्। परन्तु प्रज्ञाविषये, बुद्धिविषये, क्रियाविषये, अनुष्ठानविषये, प्राशासनिकविषये सर्वेष्वपि क्षेत्रेषु एते महान्तः भवन्ति। इतः पूर्वं मया एकम् उक्तं, तत् पुनः एकवारम् अहं वदामि।
महामहोपाध्यायः इति बिरुदं वर्तते, महामहोपाध्यायः इति बिरुदं वर्तते, परन्तु तत् बिरुदं केषां भवति इति चेत् अहं तु तस्य बिरुदस्य अर्हः भवामि, तस्य बिरुदस्य अहम् अर्हः भवामि। कुतः इति चेत् एतेषाम् अहं गुरुः, एते महान्तः भवन्ति, तेषाम् अहं गुरुः इति कृत्वा अहं महामहोपाध्यायः भवितुमर्हामि। नाम तादृशाः ते। तस्मिन्नेव समये अन्यदपि मया उक्तं, राणी सदाशिवमूर्तिमहाभागाः अत्रैव विराजन्ते, ते अपि एतत् समीचीनं वर्तते इति चिन्तयामि, समीचीनं नास्ति। एते अपि महामहोपाध्यायबिरुदस्य अर्हाः न भवन्ति। कुतः न भवन्ति इति चेत् एतेषां ये अध्यापकाः वर्तन्ते ते महामहोपाध्यायबिरुदस्य अर्हाः, यतः एते महान्तः इति कृत्वा, एते महान्तः, अत एव उक्तम्। अपि च एतैः वक्तव्यं किञ्चित् वर्तते, कुलपतिभिः वक्तव्यं किञ्चित् वर्तते, तत् यथा विश्वनाथसत्यनारायणमहोदयैः उक्तं तद्वत् एतैः अपि वक्तव्यम्। किमुक्तं तैः? अलनन्नय्य कुलेदु तिक्कनु कुलेदा भोगमु अस्मादिशं दलघुस्वादरसावतार धिषणाहंकार दोहल ब्रह्मेमयमूर्ति शिष्युडैनाडन्नेट्टिता व्योमपेशव चंद्री मृदुकीर्ति चडपिळ वंशस्वामी कुन्नट्लुगा निच्चक्तम्। अतः या कीर्तिर्मम वर्तते सा कीर्तिः एतदधीना भवति। नाम एते शिष्याः इति कृत्वा पुनः पुनः उच्यते। तत्र वीसी महाभाग मां दृष्ट्वा अन्ये वदन्ति, अहं दिल्लीं गतवान्, तत्र केचन वर्तन्ते, ते तान् जानन्ति, मामपि किञ्चित् जानन्ति, ते उक्तवन्तः मम परिचयार्थम् एते तत्र तिरुपतिविद्यापीठस्य वीसी महाभागाः वर्तन्ते, तेषाम् एते गुरवः इति, तथा मम परिचयः भवति। अतः अयम् अंशः मम सर्वात्मना आनन्दनीयः अंशः भवति। परन्तु एते एवं वर्तन्ते, वामनः इति उक्तं, तत्र बालुंडीतडु కొండదొడ్డది మహాభారంబు సైరింపగా జాలండోయని దీని క్రింద నిలువని శంకింపగా బోలదు ఈ శైలాంభోనిధి జంతు సంయుత ధరాచక్రంబు పైబడ్డ నాకేలల్లాడదు బంధులారు వీడి క్రిందం ప్రమోదంబునన్నిత్యుక్తం कृष्णेन गोवर्धन पर्वत उद्धरण संदर्भे सः उक्तवान् सर्वेपि कृष्णः एतावान् भवति अतः एतत् गोवर्धन पर्वतं गोवर्धन पर्वतम् उद्धर्तुम् अयं समर्थः समर्थो भवति वा इति चिन्तयन्ति। कथं वा एतत् पाषाण वर्षतः अस्माकं रक्षणं भवति इति ते सर्वेपि चिन्तयन्तः सन्ति, व्रजवासिनः सर्वेपि। तस्मिन् समये श्रीकृष्णः उक्तवान्, अहं बालः इति कृत्वा चिन्ता मास्तु, बालुंडीतडु కొండదొడ్డది మహాభారంబు శైలింపగా జాలండోయని దీని క్రింద నిలువని శంకింపగా బోలదు అత్ర స్థాతుం శంకాం మా కుర్వంతు ఏతే రక్షితుం సమర్థः वा न वा अथवा अयं जनः अयं बालकः एतद् उद्धर्तुम् अमुं पर्वतम् उद्धर्तुं समर्थो वा भवति वा न वा इति चिन्तापि मा कुर्वन्तु। బాలుండేతడు కొండదొడ్డది మహాభారంబు శైలింపగా జాలండోయని దీని క్రింద నిలువని శంకింపగా బోలది శైలాంభోనిధి జంతు సంయుత ధరాచక్రంబు పైబడ్డ నాకేలల్లాడదు బంధులార నీడీ క్రిందం ప్రమోదంబునన్ తాదృశः అయం మహానుభావः రామకృష్ణ महाभागः। एवं चेत्र योगीश्वरः कृष्णः यत्र बार्धवधनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम इत्युक्तम्। एवं सदाशिव महाभागाः अपि तत्र वर्तन्ते, तेषां प्रज्ञा अनन्यसाधारणी प्रज्ञा वर्तते। अहं जानामि तान्, यद्यपि मम एकमुखी प्रतिभा वर्तते, अहं जानामि मम पाण्डित्यम् एकमुखमेव वर्तते, परन्तु एते महानुभावाः वर्तन्ते तेषां बहुमुखीन प्रज्ञा वर्तते। अतः ते सर्वदा श्लाघनीयाः, समुन्नते पदे ते सन्ति, विराजन्तां बहुकालमपि अहं पुनः आशीर्भिः अभिनन्दामि। इदानीं प्रस्तुतविषयः वर्तते अवधानविषयः इति।
तत्र यत् ज्ञातं मया तत् किञ्चित् उच्यते। अत्र सर्वेपि मम इदानीं मम दृष्टिपथे अत्र ये सदस्याः वर्तन्ते ते सर्वेपि भविष्यन्तः अवधानिनः इति अहं चिन्तयामि। इतः परम् एते सर्वेपि सन्दर्भः इति कृत्वा अहं विद्यापीठीयः इति उक्तवान्, यद्यपि विषयः तथा अस्तु, किञ्चित् मम स्वातन्त्र्यं दीयताम्, अतः किञ्चित् उक्त्वा अग्रे गच्छामि। प्लीस् कृपया कृपया किञ्चित् अत्र विद्यापीठे सच्चिदानन्दमूर्तिमहाभागाः वर्तन्ते, ते गीतावधारिणः, ते नूतनतया प्रोफेसर् पदम् अधिष्ठितवन्तः, अतः ते अभिनन्दनीयाः भवन्ति। एवम् अनेके नाम भाग् इति कश्चन वर्तते, एवं प्रदीप कुमार भाग्, एवं नागराजः असोसियेट् प्रोफेसर् रूपेण, एवम् अन्येपि प्रोफेसर् रूपेण, एवं भरतभूषण दत्त, एते सर्वेपि उन्नतं पदं प्राप्तवन्तः इति तान् अभिनन्दामि। अपि च सर्वे जानन्ति एषा वैष्णवी महाभागा वर्तते, इदानीम् अत्र नास्ति सा गता भवतु, परन्तु एतेषां सर्वेषामपि अपेक्षया एषा महाभागा उन्नतं पदम् अधिष्ठितवती, गृहिणीपदं नूतनतया अधिष्ठितवती। अतः तस्याः कृते अस्माकम् एतेषां सर्वेषां पक्षतः अभिनन्दनानि दीयन्ते, आशिषः दीयन्ते। अपि च इदानीं प्रकृतम् अनुसरामि। किं भवति, ये वेदम् अधीयते ते सर्वे अवधानिनः, नाम अवधानिपदेन ते उच्यन्ते। तत्र क्लेशः कुत्र भवति, अवधानी इति किमर्थं ते उच्यन्ते इति चेत् तत्र किञ्चित् वर्तते। पुरुषसूक्तमेव भवन्तः गृह्णन्तु, पुरुषसूक्तमेव तत्र कौल् इति वर्तते। कौल् इट् ఈజ్ కాల్డ్ జంక్షన్। जंक्शन भवति, एकं पदं वर्तते अथवा एकं वाक्यं वर्तते। एतदेव वाक्यम् 82 प्रश्नेषु बहुत्र वर्तते। एतदेव वाक्यम् अथवा एतदेव पदं बहुषु वर्तते, परन्तु किं भवति, अन्यस्मिन् प्रश्ने तदनन्तरवाक्यम् अन्यविधं भवति। तत् गृहीत्वा गच्छामः चेत् नाम तद् अरण्यं भवति, तत्र गच्छामः। नाम मम अभिप्रायः सम्यक् मया प्रकटीकृतो वा न वा इति अहं पुनः यतः टीचर् भवामि अतः पुनः वदामि तद् अस्माकम् अभ्यासः भवति। नाम एकं जंक्षन् वर्तते चेत् तत्र बहु जागरूकतया अस्माकं यः मार्गः अस्माभिः अनुसरणीयः तत् दृष्ट्वा अवधानेन गन्तव्यम्। अन्यथा किं भवति, तत् जंक्षन् भवति, एवम् अस्माभिः गन्तव्यम्, अत्रापि मार्गः वर्तते, अत्रापि मार्गः वर्तते, अत्रापि एवं बहुविधमार्गाः दृश्यन्ते। तर्हि तत्र अस्माभिः गन्तव्यं, वयं कदाचित् एवं गच्छामः। अतः तत् मनसि निधाय यत्र कुत्रापि मार्गभ्रंशं तत्रापि परिहृत्य गन्तव्यं वैदिकैः। ते क्रमपाठिनः भवन्तु, पदपाठिनः भवन्तु अथवा घनपाठिनः वा भवन्तु, बहु जागरूकतया। अतः ते अवधानशब्देन उच्यन्ते। अपि च एतत् अत्याश्चर्यकरविषयः भवति। अस्माकं कोनसीमप्रान्ते एकः जनः वर्तते, सः श्रीपादमाणिक्यावधानी इत्युच्यते। वस्तुतः घनपाठः ईषत् क्लेशकरः भवति। क्लेशकरः नाम किं भवति, गतं तिरश्चीन मनूरु सारथे इति वर्तते चेत् गतं तिरश्चीनं गतं तिरश्चीन मनूरु सारथे रणूरु सारथे तिरश्चीनं गतं तिरश्चीन मनूरु सारथे इति एवं भवति। परन्तु एवमेव तर्हि
अग्रिमपदं सम्यक् न स्फुरति चेत् ते जटा घनपाठं कर्तुं ते समर्थाः न भवन्ति। अपि च पश्यन्तु सः किं करोति, वागर्थावसम्पृक्तं वागर्थप्रतिपत्ते जगतः पितरौ वन्दे पार्वती परमेश्वरः इति श्लोकः वर्तते। तं श्लोकं वयं जानीमः, पदच्छादं कुर्मः, पदार्थं जानीमः, आकाङ्क्षां जानीमः, धातूनि जानीमः, शब्दस्वरूपाणि सर्वाणि अपि जानीमः। परन्तु आबाल्यं तत् पठितम् अस्माभिः पुनः पुनः। परन्तु तर्हि वदन्तु, वन्दे इत्यारभ्य विलोमक्रमेण वदन्तु। वन्दे इत्यारभ्य विलोमक्रमेण जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति आरभ्य तत् परमेश्वर वन्दे एवं वदन्तु। वयं न शक्नुमः, वयं न शक्नुमः। परन्तु सः जनः वर्तते 82 प्रश्नेषु तत्र 240 प्रश्नाः एव संहितारूपेण भवन्ति इति अहं चिन्तयामि। नाम तत्र समग्र स्वातन्त्र्यं नास्ति, समग्रज्ञानं नास्ति। परन्तु तेषामेव प्रश्नानां पदपाठः एवं क्रमपाठः एवं जटापाठः घनपाठः इति प्रसिद्धः वर्तते। सः जनः यं कञ्चित् प्रश्नं वदन्तु, पृच्छन्तु, तत् विलोमतया सः घनपाठं करोति। सः घनपाठं करोति। अचार्य एतद् किं भवति नाम तत्र सः अवधानं कृतवान्, परिश्रमं कृतवान्, परन्तु कृतेपि परिश्रमे एतादृशविषयाः जन्मान्तर आगत प्रतिभा अधीनाः भवन्ति। न केवल एतस्मिन् जन्मनि कृतेन प्रयत्नेन ते सर्वेपि साध्याः न भवन्ति। अतः तादृशविषयेषु ते समर्थाः इति कृत्वा ये क्रमं पठितवन्तः तेपि अवधानशब्देन उच्यन्ते। वेरी इंपार्टेंट किं भवति जंक्षन् कौलु इति तैः उच्यते कौलु। अपि च यदा एकस्य प्रश्नस्य प्रश्ने अनेके अनुवाकाः भवन्ति, एकस्मिन् प्रश्ने पन्नमु इत्युच्यते, अनेके अनुवाकाः भवन्ति। एकस्य अनुवाकस्य आदिमपदं वयं वदामः चेत् अनन्तरं तत् सः वदति, सः वक्तुं शक्नोति। परन्तु किं भवति, अस्मा शून्यम् इति एकं पदं दद्मः चेत्, शून्यं वासगृहं विलोक्य शयिना दत्ता इति वक्तुं वयं न शक्नुमः, तत्र स्फुरति। परन्तु एकं पदं वयं दद्मः चेत्, एकं पदं तत्र आधारीकृत्य सः सर्वमपि प्रश्नं पठितुं शक्नोति। अतः एतादृश अवधानं तत्र आवश्यकं, एतादृशम् अवधानं तत्र प्रसिद्धं भवति। अतः ये वैदिकाः भवन्ति ते अवधानिनः इति पदेन प्रायशः उच्यन्ते। परन्तु श्रुतेन यत्तेन च वागुपासिता ध्रुवं करोत्येव कमप्यनुग्रहं। श्रुतेन यत्तेन च वागुपासिता, यदि वाक् उपास्यते चेत् अवश्यम् अनुग्रहः भवति। तदस्ततन्द्रैरनिशः सरस्वती श्रमादुपास्या खलु कीर्तिमीप्सुभिः। यदि कीर्तिं भवन्तः वाञ्छन्ति प्रयत्नः करणीयः, तन्द्राङ्गना प्रयत्नः करणीयः इत्युक्तम्। अपि च अयम् उपन्यासः न भवति, चर्चाकार्यक्रमः च अहं मध्ये मध्ये जानामि। यदि आरम्भः भवति तर्हि अग्रे गच्छामि, नाम मार्गमपि अज्ञात्वा गच्छामि। तर्हि एकं वाक्यम् उक्त्वा अहम् अस्मिन् चक्रे नाम अत्र अयं जनः वर्तते, दूरे वर्तते इति कृत्वा तं लक्षयितुं सम्यक् अहं न शक्नोमि। सः कः भवति? एकवारं उत्तिष्ठतु भवान्। भरतशर्मा महान् सन्तोषः, उपविशतु। जानन्ति अयं जनः नाम 16 वर्षवयस्कः भवति चेदपि तु अनेन जनेन किं पठितम्, अस्मिन् जन्मनि किं पठितं? कौमुदी पठिता, समग्रतया प्रबन्धाः सर्वेपि पठिताः, अथवा निघण्टवः कण्ठस्थीकृताः? अहं चिन्तयामि
एतेषां मध्ये समग्रतया तेन किमपि न पठितं। परन्तु सः वेदिकाम् अधितिष्ठति चेत् निषिद्धाक्षरी वा भवतु दत्तपदी वा भवतु निराघाटतया निरातङ्कतया सर्वमपि सम्यक् समीचीनरीत्या विलम्बम् अकृत्वा सः वक्तुं शक्नोति। कथमागतम् एतत्? नाम अहं चिन्तयामि तत् जन्मान्तरप्रतिभा एव। जन्मान्तरे गतजन्मनि अनेके जनाः अत्र आन्ध्रदेशे अवधानिनः आसन्, अनेके अवधानिनः आसन्, परन्तु तेषां भवे तेषां तस्मिन् जन्मनि यावती कीर्तिः तैः प्राप्तव्या तादृशी कीर्तिः न प्राप्ता। यावन्ति सन्मानानि तैः प्राप्तव्यानि लब्धव्यानि तानि नानुभूतानि। ते एव जनाः इदानीम् एतद्रूपेण यातद्रूपेण उद्भवन्ति इति अहं चिन्तयामि। अन्यथा कथमेषा प्रतिभा आगता? अतः यद्यपि प्रयत्नलभ्यापि भवति, अपि च जन्मान्तरवशात् आगतः कश्चन दृढसंस्कारः अपि भवति, प्राक्तनजन्मविद्या भवति। अतः ते सर्वथा पण्डितापेक्षा, यद्यपि पण्डिताः महान्तः ते सर्वेपि सर्वदा अस्माकं नमस्करणीयाः भवन्ति, तत् सत्यं। परन्तु अवधानिनः अपि तेषां या प्रतिभा वर्तते तस्याः प्रतिभायाः कृते ते सर्वदा अस्माभिः श्लाघनीयाः भवन्ति। इदानीं तद्विषये किञ्चित् अवश्यं वक्तव्यं भवति। पुनः अहं विरमामि, प्लीस् अन्यथा मा चिन्तयन्तु अधिकभाषणस्य कृते। अनुगृहीताः अत्यन्तम् आचार्याः वयं। अत्र चर्चायाः आरम्भे प्रश्नत्रयम् उद्भावितं, यत्र प्रश्नद्वयम् अवशिष्टमस्ति इदानीम्। अवधानकला अन्तर्गताः विषयाः के इति एकं, तस्य प्रचारः प्रसारः कथं भवितुमर्हति इति अपरं। तत्र किञ्चित् प्रथमावृत्तिः इतोपि न समाप्ता इति कृत्वा अग्रे भवन्ति। तेषां विषये प्रश्नान्तरम् अनन्तरं भविष्यति मध्ये। तत्र आदौ मया काचित् समस्या तत्र समर्पिता अस्ति, तत्र तस्य पूर्णविषये विस्मरणं जातम्। इदानीं पुनः धरामि, धृत्वा हुतासनश्चन्दनपङ्कशीतलः इति तावत् समस्या भोजप्रबन्धे वर्तते। एतादृशसमस्याः नैकाः समस्याः सन्ति तत्र, तथापि तावत् हुतासनश्चन्दनपङ्कशीतलः इति समस्या अस्ति। नाम हुतासनः नाम अग्निः। तत् अग्निं यदि वयं स्पृशामः चन्दनवत् शीतलं भवति वा अत्युष्णं भवति वा? अत्युष्णमेव भवति। परन्तु समस्या एवमस्ति, हुतासनश्चन्दनपङ्कशीतलः इति, चन्दनपङ्कवत् तत्र शीतलः वर्तते इति। तदानीं सर्वेपि कवयः ये वर्तन्ते भोजस्य तत्र सभायां, ते सर्वेपि पृष्टाः इमां समस्यां पूरयन्तु इति। तत्र पूरयन्ति न समर्थाः। पूर्वतनरात्रौ तावत् भोजेन दृष्टः अयं सन्दर्भः, अतस्तावत् तं सन्दर्भं पुरस्कृत्य अनेन समस्या इयं कल्पिता दत्ता च। तस्यां सभायां कालिदासः नास्ति। तत्र राज्ञः आग्रहवशात् सः तत्र सभातः प्रेषितः, अतः कालिदासः एक एव पूरयितुं समर्थः इति तावत् तं कालिदासम् आनीतवन्तः। तदानीं तेन यथादृष्टम् अनेन तत्र सन्दर्भोऽयं यथादृष्टः अनेन तावत् भोजेन तथा तावत् पूर्णं कृतं। सुतं पतन्तं प्रसमीक्ष्य पावके, सुतं पतन्तं प्रसमीक्ष्य पावके, न बोधयामास पतिं पतिव्रता। पत्युः तावत् शिरः तस्याः उत्सङ्गे अस्ति, तथापि तावत् स न बोधयामास पतिं पतिव्रता। शिशोः वयः कियद् इति चेत् केवलं द्विहायन सः शिशुः, अतः सः गच्छन्नस्ति, अग्निं प्रविशन्नस्ति। अतस्तावत् तदा भवत् तत्पतिभक्तिगौरवात्
तदा भवत् तत्प्रतिभक्ति गौरवात् हुताशनः चन्दनपङ्कशीतलः इति तावत् अत्र मम पूर्णं भोजस्य तावत् भोजप्रबन्धे विद्यमानः तत्र अयं श्लोकः। एतादृक्समस्याः नैकाः सन्ति इति वक्तुमेव तत्र प्रयासः आसीत् मम, आयासश्च। अतः इदानीं तत्र श्रीमन्तः अस्माकं ज्येष्ठाः अग्रजाश्च। श्रीमद्भ्यः गुरुभ्यो नमः। सदाशिवसमारम्भां रामसूर्यार्यमध्यमां सम्पदानन्दपर्यन्तां वन्दे गोष्ठीम् इमां हृदा। अत्र समागताः सन्ति पद्मनाभराव महोदयाः, प्रजावत्यः अपि सन्ति, तयोः स्वागतं व्याहरामि। आप सभी वहाँ से आए, मैंने उत्तर भारत से जो हमारे गणमान्य कुलपति जी वगैरह आए, मैं आपका भी स्वागत करता हूँ। अभी ये प्रश्न ये है कि अवधान विद्या कहाँ से है, कहाँ तक सीमित है, ये है। माने हमारे गुरुजी ने बताया, आपने भी बताया, वो वेद से आया, वेद काल से नहीं, वेदाभ्यास से आया। वेद का काल नहीं है, इनका मान्यता है। हमें भी अपौरुषेय वेद कहते हैं, और अपौरुषेय वेद कहने से मैंने वहीं से आया। अब देखिए, आप शुरू में कहा कि पुरुष सूक्त में माने तमसस्तु पारे तमसः परस्तात्, ये कौल है। तमसस्तु पारे तमसः परस्तात्। हमारे याचेंद्र जी आगे, भुवन नमस्कार नमस्कार जी, नमस्कार। मैंने वहीं से आया, जो तमसः परस्तात् तमसस्तु पारे, वो पीछे गया तो फिर वही घूमता रहता है। हमारे विष्णु सहस्त्र नाम में भी कई नाम इतने हैं कि यहाँ से शुरू करेंगे, भगवान का दर्शन होने के तक भी पूरा नहीं होगा, क्योंकि उसी का इधर से उधर, उधर से इधर हुआ चला जाता है जब तक हम किताब नहीं देखेंगे। और उसका कंठस्थ जब करेंगे तो कंठस्थ भी बड़े अवधारणा से करना है, वही अवधान है, चित्तैकाग्र्यम अवधान। माने उसी में जो कहते हैं कि चित्त से, एकाग्रता से उन पदों को याद करके हम करेंगे तभी होता है। माने हमारे कृष्ण यजुर्वेद में गोहन्नम एक अनुवाक का, वो कहते हैं कि अगर ये जो अनुवाक ढंग से नहीं पढ़ेगा तो गुहा में जाकर के अंधा हो जाएगा, कुछ भी नहीं कर सकते। आपने कई घनपाठ भी कहा, घनपाठ से भी आगे पीछे का जो आगे नहीं होगा तो ठीक नहीं होता। माने क्योंकि वो पद नहीं मिला, वो तो आगे नहीं होता। पद पाठ भी नहीं कर सकते, क्रम पाठ भी कर सकते, ये तो मेरा अनुभव है। और ये वहाँ तक क्यों, चमकाध्याय में माने जो कुछ है उसको आगे पीछे हो गया तो हम उसको ग्रहण करना बड़ा मुश्किल है। यही संपदानंद मिश्र जी ने कहा, पहला ग्रहण है वो भी अवधान है। उसके जो है ग्रहण धारण पटुट बालः, ग्रहण और धारण करते हैं वही बालक होते हैं। और ग्रहण धारण पटुट बालः, वो धारण भी होना चाहिए और उसके बाद स्मरण भी होना चाहिए। इस तरह का जो है वो अवधान कला वहीं से शुरू हुई। माने वेदाभ्यास समय से शुरू हुई, धीरे धीरे जाकर के हमारे जो साहित्य में आ गया, आगे विषय में भी आ गए। माने ये 3 दिनों में जो अवधान या हमने किया, माने पहले आपका हमारा जो है मानसिक माने एक संवाद है। मैं यहाँ बैठ करके सोच रहा था कि माने ये जो नई शिक्षा नीति के संदर्भ में भारतीय विज्ञान परंपरा, इंडियन नॉलेज सिस्टम में हमारी परंपरा क्या है, उसमें सोच किया। वो आपने भी किया, आप तो 20 साल पहले किए। अब इसके बाद हमारे यहाँ जो शोध प्रबंध के विषय में कोई विषय है वो क्या दें। तो उसी समय मैंने सुझाया कि ये जो इतने अवधान कला है, उस अवधान कला में हमारे पूर्वजों ने जब कहाँ तक किए,
इससे योग के साथ क्या संबंध है। मैंने उसके बारे में कल परसों चर्चा की। जैसे हमने सोचा कि ये जो अवधान कला है आंध्र का ही है, ये तो हमारा यूनिक फीचर है, ये तो सिग्निफिकेंस है, हमने यही सोचे। मैंने एक बार जो है ICPR के जो कॉन्फ्रेंस में मैं गया तो वहाँ एक जैन मुनि आकर के अवधान शुरू किए। मैंने सोचा कि अवधान कहाँ है, ये कहाँ से आया। मैंने हमारा है, ये कहाँ से आया। मैंने देखा तो वही बिल्कुल वही है, गणितावधान है, जो कुछ है वो है, उसी को वीक्षात ध्यान कहते हैं वे। उसके बाद जैन दर्शन में देखा तो वीक्षात ध्यान है, और दूसरा जो है आपका वो और ध्यान है वीक्षा ध्यान, कायकल्प ध्यान, कायकल्पा ध्यान। मैंने योग शास्त्र में अपने जो ये शरीर है, शरीर का दूसरा शरीर होता है वही कायकल्प है। मैंने उससे वो देखते हैं। मैंने मास्टर CV का वही शायद मैं सोचता हूँ, अभी तक मुझे अंदाज़ा नहीं है। मैंने उस तरह का कायकल्प ध्यान जैन दर्शन में देखा। आपसे जो है संप्रदान जी से जब बात हुई, उन्होंने कहा कि क्यों इसको आगे नहीं ले गए। तो उनका ध्यान है वो ध्यान गोपनीय है, गोपनीय होने से जो है बाहर नहीं देना है, इस तरह वहीं तक सीमित हो गया। फिर उसमें चिंतन किया, चिंतन करने के बाद अपने एक अवग्रह शब्द कहा। वो अवग्रह भी जो है कल ताणावधान में उन्होंने अवग्रह कहा। वो तो यदि क्या वो शब्द तो उन्होंने किया ना, उसको पकड़ते हैं, उसको जोड़ते हैं, उसी अवग्रह कला के रूप में उन्होंने कहा। जैसे अवग्रह है, चित्तैकाग्र्यम अवधानम है, अवधानम समाधानम प्रणिधानम तथैव च, वो है हमारा ये अमरकोश में। ये तीनों शब्द योग शास्त्र के संदर्भ में आ गया, इसी से शुरू हुआ। फिर उसी का जो है एक बार मैं बताता हूँ, मैंने काव्यशास्त्र विनोदेन कालो गच्छति धीमता, वो विनोदात्मक है। ये विनोद छोड़ करके फिर उसका विवादास्पद हो गया तो उसका ज़्यादा वह अंतर्लीन हो गया, वो समाज से दूर हो गया। मैंने इसी में विनोदात्मक के रूप में बाणभट्ट कहते हैं कि शूद्रक उनके जो दिवस मनयिषीत, उनका दिन कैसे बीताता था। वो कहा कि कदाचित अच्युत का मात्र च्युत बिंदु नहीं अक्षरच्युत का मात्राच्युत का बिंदुमती गूढ़ चतुर्थपाद प्रहेलिका प्रदानादि। आपने कहा ये सभी जो है दिनों होते थे। मैंने उसी विनोद से वो समय बिताते थे। मैंने उसमें देखिए हमारा श्लोक है ना, माने बिंदुच्युत माने किमपि किमपि मंदम मंदम आसक्ति योगात् अविरत कपोलं जल्पतो रक्रमेण असिधल परिरंभम व्यापृत दोष्णो अविदत गतयामा रात्रि रेवम व्यरंसीत। उससे वो बिंदु लगाने से क्या होता है, बिंदु छोड़ने से क्या होता है, उस तरह का भी उन्होंने कहा। और इसी तरह का मैंने एक काव्य प्रकाश में आया। काव्य प्रकाश में जो मयूर और बाण के बारे में, मयूर का कुष्ठ रोग हो गया। क्यों हो गया, तो बाण कोई काव्य लिख रहे थे, उस समय बाहर बैठ करके ये जो करते थे वो उनका जो है ना माने वो प्रणय से उस समय देखिए माने गतप्राया रात्रि कृशतनु शशि शीर्यत इव प्रदीपोयम निद्रावशमुपगतो घूर्णित इव। माने वो तो अपना जो तेल तो पूरा हो गया तो वो निद्रा में उपगता, माने अभी हो गया। प्रणामांतो मानः तेजसे न तथापि क्रुधम हो, यहाँ तक वो लिख के वो आगे क्या कर रहा है नहीं होगा। माने उसका जो है मयूर ने कहा कि कुछ प्रत्याशक्त्या हृदय मपिते चंडी कठिनम, ये पाद का जो है उसमें ये हो गया। मैंने उससे जो कुछ हुआ है ये चतुर्थ पाद का ये भी कर सकते हैं। और आगे जो है
ये देखिए हमारा प्रसिद्ध है दारुभूतो मुरारी, माने स्मारं स्मारं स्वगृह चरितम दारुभूतो मुरारी, एका भार्या प्रकृति अचला चंचला च द्वितीय। भू अचला है ना, मैंने उसको कोई स्पंदन नहीं है, चंचला च वो घूमती रहती है, द्वितीय लक्ष्मी। और पुत्रोनंगा, उसके शरीर नहीं है लेकिन वो झगड़ता रहता है, कहीं त्रिभुवन देवी, कहीं भी जो है वो कला करके वो घूमता रहता है और उसको अपने को परेशान करता है, नीम था। और उसके बाद है दुर्निवार, वो तो अनवांटेड है या तो एंटी सोशल एलिमेंट ऐसा पुत्र हो गया। उसके बाद शेषा सैया वसति ही उदति ही वाहनम पन्नगारी, यहाँ सोने जाएगा तो वो आ गया तो ये चला जाएगा। एवं रूपेण स्मारं स्मारं स्वगृह चरितम दारुभूतो मुरारी। मैंने इसी तरह का आप ये सब कुछ जो है अवधान प्रक्रिया में जब आए, और ये सभी जो है अवधान प्रक्रिया में समस्या पूर्ति के रूप में जो भोजराज का जो भोज प्रबंध में कई आए, मैंने आप देखते हैं कि गुलु गुगुलु गुगुलु समस्या है, गुलु गुगुलु गुगुलु। मैंने इसका पूर्ण किया, कालिदास ने किया, किसी ने किया, लेकिन वो जो भोज प्रबंध जिसने लिखा उसकी प्रतिभा मानते हैं। जम्बू फलानि पक्वानि पतंति विमले जले कपिकंपित शाखाभ्या गुलु गुगुलु गुगुलु। मैंने इस तरह को समस्या पूर्ति आ गए तो इससे भी अवधान कला आगे गई। और इस तरह के कई विषय हैं, मैंने शास्त्र से भी होता है ना, मैंने उसमें कुछ करने का साहब आ गए वाరు వచ్చారు మనం ఇంక టైం ఇప్పుడు ఒకటండి కాళిదాస సమये ఏకం గృహం तस्मिन् गृहे एकः भूतः आविष्टः नूतनतया निर्मिते गृहे। यदा यदा तत्र सः गृहप्रवेशार्थं गतः तदा तदा स भूतः तत्रैव सर्वानपि ग्रसति स्म, उनको खा लेता था। उस समय देखा कि ये राजभवन है, इतना सुंदर बनाया, बनाने के बाद हमें क्या है ऐसा हो रहा है। तो कालिदास तक वो पहुंच गया। कालिदास वहां जाकर के उसने देखा तो वो भूत है, जितना जो अध्ययन किया किसी को भी अपना पढ़ाया नहीं। मैंने आपने कहा ना, मैंने पिछले जन्म में कई जो अवधान उन्होंने किया उसका उपेक्षित रहा, अभी आज जो है ये इतना प्रसिद्धि हो गई। मैंने इसी तरह का जो उस समय जो है ये कालिदास ने वो किसी को कई ग्रंथ तो पढ़ाया नहीं, इसलिए महाभूत हो गया, ब्रह्मराक्षस हो गया। और कालिदास एक रात को गया, सभी लोगों ने मना किया कि आपको खा डालेगा, क्यों हम अंदर जा रहे हैं। और उस समय ये तो इस भूत को मैं कर दूंगा। मैंने उसके शास्त्र और काव्य जोड़ करके बताया। मैंने पाणिनि के सूत्र हैं, मैंने एकस्य द्वे वृद्धो योना और त्रिपुंबच्चा एको गोत्रे, ये सूत्र तो व्याकरण के सूत्र हैं। और ये दत्तपदी ले करके एक एक का एक एक पाद बनाया, एक एक व्याम में कहा। मैंने चार भागों में एक एक सुनाया तो वो प्रसन्न हो गया। मैंने एकस्य द्वे कुमति सुमति कुमति संपदापत्ति हेतु, वो प्रथम याम में कहा। मैंने कुमति सुमति दो होते हैं, अच्छी मति या बुरे। मैंने उसके अच्छे से जो है संपत्ति होती है, बुरे से आपत्ति होती है, इसे कहा। उसके बाद स्त्री पुंगच्च, मैंने उसमें एकस्य द्वे कुमति सुमति संपद आपत्ति हेतु एकस्य न सर्वस्य द्वे कुमति सुमति संपद आपत्ति हेतु वृद्धो योना, मैंने बुद्ध संज्ञा का लोप होता है, इस तरह का कहा। सहपरिचया त्यज्यते कामिनी भी,
माने जो बूढ़े लोग, किसी का उसकी पत्नी एक जवान से मिल गया तो उसको छोड़ देती है, ये है इसमें। एको गोत्रे प्रभवति पुमान, यह कुटुंब में विभक्ति, एक ही जो है अपने कुटुंब को संभाल लेता है। स्त्री पुंगुच्च प्रभवति यदि तद्धि गेहम विनष्टि। इस तरह का जो है ये कालिदास ने ये कहा तो ब्रह्म राक्षस दूसरे दिन मैंने प्रणाम कर दिया, आपको क्या चाहिए, तो इस घर को छोड़ो और कहीं दूसरे जगह जाओ। मैंने इस तरह की कहानी भी मैंने हमारे जो दत्तपदी हो और समस्या हो, ये सारे इसमें आया। मैंने उन्होंने ऐसे ही किया, करने सूत्रक ने ये कहा बाण भट्ट तक ये जो प्रसंग आया है, इस तरह का जो है अभी तक अवधान विद्या सीमित नहीं है। मैंने उसी में आगे कुछ करके मैं छोड़ देता हूँ, विराम करता हूँ। जैसे पहले जो है वो अवधान सभी जगह में थे, मैंने उस तरह का जो है कई अवधान हमने देखा। इसको मैंने आप और दोनों मिल करके एक ही उसी में गए, तो उसमें जो है वो स्मरण शक्ति का अवधान कुछ है, मैंने इसी तरह का प्रज्ञा शक्ति के अवधान कुछ है, प्रतिभा शक्ति के अवधान कुछ है। मैंने उसका प्रतिभा में जो उसका जो है ध्यान रखेंगे, मैंने उसी प्रतिभा से ही सारे काव्य निकलता है। और प्रज्ञा है, मैंने जैसे तालावधान है, घंटावधान है और वो नृत्यावधान है, ये सारे प्रज्ञा से जो निकले हैं। और प्रतिभा से काव्यावधान अभी जो है पद्मनाभ राउत जी से मैंने ये प्रश्न किया, उन्होंने कहा कि ये तो अवधान मैंने हम यहीं तक सीमित हो गए, वही भाषावधान तक आ गए। लेकिन उससे आगे भी अवधान है, आपने गिन रखा है कि 14 अवधान है। तृणावधान है, भुजावधान है, नेत्रावधान है, घंटावधान है और तालावधान है। मैंने इस तरह का कई जो है अवधान आपने गिन रखा है। मैंने वो पुराने जमाने में इनने बहुत इस पर शोध किया, मैंने उसी शोध से इतने निकले, ये कहाँ चले गए, हमारा धनुर्विद्या कहाँ गई। भारतीय ज्ञान परंपरा में जो है गांधार विद्या तो बची है, और धनुर्विद्या कहाँ गई। मैंने अर्थशास्त्र तो है, लेकिन कितने पढ़ रहे हैं। इस तरह का ये जितने अवधान प्रक्रिया है, इसको आगे जा करके मैंने हमें क्या इसकी रक्षा करें, और मैंने इसका उपाय है, इसके अंश क्या होते हैं। अभी जो है हम मैंने जो संयोजक से विनम्र निवेदन करता हूँ, आपसे दूसरा अंश शुरू करें। जी, अत्यंतम अनुगृहीताः। अभी इस चक्र में हम लोगों ने अवधान का महत्व समझा और अवधान का विकास कैसे हुआ, इतना तो हमने समझ लिया। मगर मेरा अग्रिम चक्र के लिए एक प्रश्न सभी पैनलिस्ट से है कि अवधान कला की जो दशा और दिशा है, एक तो है कि अवधान कला सनातन कला है, जहाँ वेद से हम इस कला को हम दिखा रहे हैं। मगर आज के परिप्रेक्ष्य में जहाँ भी सनातन शब्द लगा हुआ है, वो प्रश्न चिन्ह वहाँ लग जा रहा है। तो इस कला का आज के परिप्रेक्ष्य में क्या उपयोगिता है, ये प्रश्न है। यदि अत्यंत उपयुक्त है तो इसको आगे बढ़ाने के लिए क्या उपाय हैं। तो ये दो प्रश्नों को सभा के सामने मैं रख रहा हूँ। शुरू से आज संपदानंद मिश्र जी शुरू किया, आप ही से दोबारा इसका भी आरंभ करना चाहते हैं। जी, अवधान के सांप्रतिक स्थिति को देखेंगे। मैंने जितने अवधान देखा है, अष्टावधान हो, शतावधान हो, तो कोई भी देखता है तो ये अवधान देखकर ऐसे भान होता है कि अवधान के लिए बहुत विद्वत्ता चाहिए। अवधानी बनने के लिए किसी को कवि होना है, भाषा का ज्ञान होना चाहिए, शास्त्र का ज्ञान होना चाहिए, फिर भाषा कौशल भी होना चाहिए, प्रतिभा की आवश्यकता है, प्रज्ञा की आवश्यकता है, स्मृति की आवश्यकता है, ग्रहण, धारण, स्मरण, प्रतिभा, सर्वविध सामर्थ्य युक्त होना चाहिए। तो वो देखकर कभी लोगों को लगता है कि शायद अवधानी लोग जो होते हैं वो कोई ऐसे मतलब भगवान की कृपा से पैदा हो जाते हैं
और वो भाग्य जिसका है वही अवधानी बनता है, इस प्रकार का भान होता है और वहां तक अवधान सीमित होकर रहा है। लेकिन एक अवधानी कैसे बनता है? अवधान करने के लिए जो साधना है, जो डिसिप्लिन है, जिस श्रृंखला में रहते हैं, जिस प्रकार की साधना की आवश्यकता है, वो जो प्रिंसिपल्स है उसका, इस पर जैसे उन्होंने जैन मुनियों को देखा, तो इस प्रकार जैन शास्त्रों में भी, बौद्ध शास्त्रों में भी मन के विकास, ये जो ग्रहण धारण स्मरण सामर्थ्य का विकास का एक प्रक्रिया जो है, वो प्रक्रिया लिपिबद्ध है, मतलब वहां पे साहित्य में उपलब्ध है। जैसे अवग्रह की बात होती है कि उनकी जो परीक्षाएं होती है मन के विकास के लिए, स्मृति के विकास के लिए, धारणा सामर्थ्य के विकास के लिए जो प्रक्रियाएं हैं, तो मेरा मानना यह है कि, और इस हमारी परंपरा में भी अवधान का प्रशिक्षण जब होता है, पहले दिन एक जो उनको बोलना था कि अवधान प्रशिक्षण कैसे होते हैं, हम नए नए अवधानी कैसे बनाते हैं, किस प्रकार हम प्रचोदित करते हैं, उनको प्रेरित करते हैं कि वो नए अवधानी बने। तो वो प्रक्रिया को ट्रांसलेट करके व्यावहारिक दृष्टि से नई शिक्षा नीति अगर भारतीय ज्ञान परंपरा को आगे बढ़ाने के लिए केंद्र में रखता है और रखती है और उसी प्रकार काम होता है, तो क्यों न अवधान को हम पाठ्यक्रम का एक अंश बनाएं। जहां जहां भारतीय ज्ञान परंपरा विषयक कोई भी पाठ्यक्रम बनता है, इंडियन नॉलेज सिस्टम पर एमए होता है, पीजी डिप्लोमा होता है, सर्टिफिकेट कोर्स होता है। मैंने अभी अभी अनाउंस किया है मेरा अपना एक इनोवेटिव इंडियन नॉलेज सिस्टम सर्टिफिकेट कोर्स 45 घंटे की एक 3 क्रेडिट कोर्स, उसमें अवधान को एक विषय के रूप में मैंने रखा है कि लोग अवधान के बारे में जाने। अगर ये पाठ्यक्रम में आता है तो उसका प्रचार प्रसार बहुत हो सकता है। ये एक पहला बिंदु है कि हम वो जो प्रिंसिपल है उसको ट्रांसलेट करें और हर प्रकार के कोर्स में, जैसे बच्चों के लिए K-12 बच्चों के लिए हो या यूनिवर्सिटी के बच्चों के लिए हो या साधारण जनता के लिए हो, हम पाठ्यक्रम में जरूर अवधान का कुछ अंश हम रखें। अवधान के इतिहास के बारे में बताएं, अवधान क्या होता है उसके बारे में बताएं। प्रधान रहा है। एक विषय तो है कि ये अवधान कला, दूसरा विषय है संस्कृत में बाल साहित्य। वो बाल साहित्य के माध्यम से भी हम अवधान के जो प्रकार है उसको कुछ ना कुछ उसमें डालते हैं बाल साहित्य में, और वो बच्चों के पास हम पहुंचाते हैं। एक तीसरा विषय मेरा रहा है कि प्रीनेटल एजुकेशन, जो काम हम मतलब गर्भ से पहले, जन्म होने से पहले भी, जैसे अष्टावक्र को हम पाते हैं, प्रहलाद को, ध्रुव को और अभिमन्यु को,
ऐसे जैसे बालक बनते हैं वो जन्म से पहले सीख के बनते हैं। वो कैसे? माँ बाप के संस्कार से आता है। जन्म पूर्ववर्ती शिक्षा एक विशेष शिक्षा होती है। एक माँ बाप का चेतना क्या होती है गर्भ के समय, उनके फिजिकल, साइकोलॉजिकल, मेंटल, इमोशनल, सेंसेशनल एनवायरनमेंट, क्लाइमेट क्या होता है, उसके ऊपर डिपेंड करता है बच्चा कैसा पैदा होगा। एक माँ बाप चाहे तो एक अवधानी को पैदा कर सकते हैं। तो यहाँ तक हमको लेने का है। तो इसी प्रकार शिक्षा व्यवस्था में जो जो संभावनाएं हैं वो सारी संभावनाओं को ध्यान में रखकर हम अवधान के लिए काम करें, आगे बढ़े। ये 3 बिंदु मैं देता हूँ। इसके अतिरिक्त भी बहुत सारे बिंदु है मेरे पास जो धीरे धीरे हम अगले सत्र में भी, क्योंकि ये अवधान संगम का पहला चरण है, इसका द्वितीय चरण, तृतीय चरण, इस प्रकार के बहुविध विषय को लेकर हम चर्चाएं करेंगे। एक और विषय जो मेरी इच्छा है कि अवधान कला को एक राष्ट्रीय मान्यता मिले, अवधान कला को एक नेशनल रिकॉग्निशन मिले, जिससे बाकी कलाओं के कलाकारों को सरकार की तरफ से स्टाइपेंड भी मिलता है, सरकार की तरफ से रिकॉग्निशन मिलता है, सरकार की तरफ से एक विशेष पुरस्कार रहता है। क्यों न संगीत नाटक एकेडमी में अवधानियों के लिए एक विशेष पुरस्कार रखा जाए, जिससे प्रोत्साहन मिलेगा अवधानियों को। तो ये सब काम तभी हो सकता है जब हम इकट्ठा होकर उसके बारे में लोगों को बताएं, सरकार को बताओ, और विथ एविडेंस हम जाएं। बिना एविडेंस बात करने से कुछ नहीं होएगा। तो ये सब था पर्पस ये अवधान संगम का, जिससे हम सब लोग मिलकर इस पर विचार करें, चर्चा करें और काम में लगे रहे, तो एक ना एक दिन हम सफल होंगे इसी काम में। धन्यवाद। धन्यवादाः। अत्यन्तं प्रशंसनीयाः उपायाः स्फोरिताः, अवश्यं एते पालनीयाः एव भवन्ति। अस्माकं समये 15 निमेषाः सन्ति, अतः एतेषु एतस्मिन्नेव समये त्रयाणामपि अभिप्रायः सङ्ग्रहणीयः अस्ति। आदौ अहं प्रोफेसर् सदाशिवमूर्तिमहोदयान् सम्प्रार्थये, यः प्रश्नः अस्मिन् चक्रे उपस्थापितः तद्विषये किञ्चित् स्वाभिप्रायं प्रकटयन्तु। सभाय नमः। पूर्वम् आदौ अस्माभिः चिन्तितमेव, वस्तुतः तत्र आवृत्तित्रयं भवतु, प्रथमावृत्तिगतविषयः एकः, द्वितीयावृत्तिगतः एकः विषयः, तृतीयावृत्तिगतः इति। परन्तु समयाभावात् द्वितीय तृतीय आवृत्तिगतविषयद्वयमपि तावत् इदानीमेव अहं समर्पयितुमिच्छामि। वस्तुतः तत्र अस्माकं मनसि कानिचन तत्र कांश्चन अंशान् मनसि निधाय वयम् आगतवन्तः, परन्तु गुरुभिः यद्यदुच्यते तत्र बीजानि बहूनि उपलभ्यन्ते, अतस्तावत् तत्र मार्गः अन्यथा गच्छति। अतः तत्र विनोदशब्दः प्रयुक्तः एतैः। अवधानं किमर्थमिति चेत् केवलं तत्र पाण्डित्यप्रदर्शनार्थमेव नैव, सामर्थ्यप्रदर्शनार्थं वा प्रतिभाप्रदर्शनार्थमेव नैव, परन्तु विनोदार्थमिति। विनोदशब्दस्य कः अर्थः इति चेत् आनन्दः, उत्साहः इत्यादिकम् अस्माभिः कथ्यते, परन्तु विशेषेण दुःखं नुदति इति विनोदः इति तावत्। अतः अस्मासु विद्यमानदुःखं यत् वर्तते तस्य दुःखापनोदार्थं, अपनोदनं नाम किमिति चेत् अस्मासु विद्यमानक्लेशः यः वर्तते तं क्लेशं विस्मृत्य आनन्दम् अनुभवामः इति कारणात् विनोदः इति कथ्यते। अतः तत्र अवधानं कुत्र वर्तते इति चेत् कुत्र नास्ति इति प्रष्टव्यं। लोकात् विद्यां प्रति, लोकात् शास्त्रं प्रति अवधानं गतं। तत्र अवधानेषु अग्रगण्याः के इति वयं गणनं कर्तुं प्रयत्नं कुर्मश्चेत् तत्र अनामिका सार्धवती बभूव इति गृहिण्यः, मातरः, अस्माकं गृहेषु विद्यमानाः मातरः याः वर्तन्ते ताः एव उत्तमोत्तम अवधानिन्यः इति तावत्। तदनन्तरमेव वयं सर्वेपि तावत्। माता भोजनं कल्पयति चेदेव वयं किमपि तत् शक्त्या अवधानप्रदर्शनं कर्तुं शक्नुमः, अतस्तावत् तथा अस्ति। अनन्तरं तावत् अवधानकलायाम् अस्माभिः तत्र उक्तं तत्र कीदृशंशाः भवितुमर्हन्ति। प्रायशः अष्टावधानं यदि वयं स्वीकुर्मः तत्र अष्टावधाने समस्यापूर्णमस्ति, दत्तपदी अस्ति, तत्र न्यस्ताक्षरी वर्तते, एवमेव निषिद्धाक्षरी अस्ति,
पुराणमस्ति इत्यादयः वर्तन्ते। एतादृशंशाः कति भवितुमर्हन्ति इति चेत् वयं प्राचीनग्रन्थान् नाम सुभाषितरत्नभाण्डागारादिग्रन्थान् वयं पश्यामश्चेत् 270 अंशाः वर्तन्ते। तेषु 8 अंशान् अथवा तावत् तत्र 10 अंशान् अथवा 6 अंशान् शतांशान् वा स्वीकृत्य तत्र भिन्नभिन्नरूपेण शतावधानम् अष्टावधानम् इत्यादि अवधानानां कल्पनम् अस्माभिः क्रियते। परन्तु अवधानविद्यायाः तत्र कारणं किमिति अहं वक्तुमिच्छामि। एतैः उच्यते बुद्धिप्रकाराः 5 प्रकाराः सन्ति। स्मृतिः, मतिः, बुद्धिः, प्रज्ञा, प्रतिभा इति। स्मृतिर्नाम स्मृतिर्यतीतविषया, मतिरागामिगोचरा, बुद्धिस्तात्कालिकी ज्ञेया, प्रज्ञा त्रैकाल्यगोचरा, प्रज्ञा नवनवोन्मेषशालिनी प्रतिभामता इति तावत् एवम् एतेषां निर्वचनम्। अतीतविषयस्य तावत् तत्र समर्थनं यत् करोति सा स्मृतिः इति कथ्यते। धारणा, अत्र अवधाने ढकारत्रयम् आवश्यकं भवति। धारा, धारणं, धोरणिः इति तावत्। अतस्तावत् अत्र धारणं सम्पादयितुम् इच्छामश्चेत् तत्र स्मृतिः अपेक्षिता। अनन्तरं मतिरागामिगोचर, अग्रे कस्य अंशस्य निषेधं कर्तुम् इच्छति तत्र पृच्छकः इति। पृच्छकः अपि तावत् तत्र समप्रज्ञावान् अस्ति। अतस्तावत् पृच्छकः किं पृच्छति इति मतिः तत्र सारणीया भवति। बुद्धिस्तात्कालीज्ञया, एतस्मिन् काले मया किं करणीयम् इत्यत्र तत्र जागरूकेण भवितव्यम् अवधानिना। अनन्तरं प्रज्ञात्रैकाल्यगोचर, नाम प्रज्ञया तावत् यत् यत् अवधानरूपेण प्रदर्श्यते तस्य धारणार्थं तावत् तत्र कालत्रयस्य विषये तत्र तस्य विषयस्य उपरि प्रभुत्वम् आवश्यकम्। अनन्तरं प्रतिभावशात्, प्रतिभा नाम तत्र कारयित्री प्रतिभा, भावयित्री प्रतिभा इति द्विधा वर्तते। कारयित्री प्रतिभा कविगता, अवधानिगता, भावयित्री प्रतिभा पृच्छकगता, सभागता च। अतस्तावत् उभावपि समप्रतिभावन्तौ भवेताम्, तदानीमेव तावत् भवति इति तावत्। इदानीम् उपायान् कांश्चन उक्त्वा, नैके उपायाः सन्ति, उपायान् कांश्चन तावत् उक्त्वा अहं तत्र मम प्रयत्नात् प्रसङ्गात् विरंस्यामि। तत्र प्रथमं तावत् कश्चन पेरडी निर्माणं करणीयं। तत्र विविधवृत्तानां ज्ञानम् आवश्यकं। वृत्तानां ज्ञानार्थं पूर्वकवीनां तावत् ग्रन्थाः पठनीयाः भवन्ति। तत्र विविधवृत्तानि यानि वर्तन्ते, उदाहरणार्थं स्रग्धरावृत्तं वर्तते। प्राची भागे सरागे धरणिविरहणि क्रान्तमुद्रे समुद्रे निद्राळौ नीरजाळौ द्रुतमुदि कुमुदे कोकलोके सशोके आकाशे आशावकाशे प्रतपसि सेविते निर्विकारे चकोरे कन्दर्पे नल्पदर्पे विकिरति किरणांशार्वरी सार्वभौमः इति तावत् स्रग्धरावृत्तं वृत्ते तावत् श्लोकः एकः वर्तते। एतादृशश्लोकाः 100 श्लोकाः तत्र बुद्धिगताः भवेयुः। तदानीं किं भवति, गमनशैली कथमस्ति इति तावत् अस्माभिः अवगन्तुं शक्यते। निषिद्धैरप्येभिर्लुलितमकरन्दो मधुकरैकरैरिन्दोरन्तश्चुरितैव सम्भिन्नमुकुलः विधत्तां सिद्धिन्नो नयन सुभगामस्य सदसः प्रकीर्णः पुष्पाणां हरिचरणयोरञ्जलिरयम्। एतत् शिखरणीवृत्तं। जटाकटाः सम्भ्रमभ्रमन्निलिम्प निर्झरी विलोलवीचि वल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलल्ललाटपट्टपावके किशोरचन्द्रशेखरे रतिप्रतिक्षणं मम। अयं श्लोकः तावत् पञ्चजामरवृत्ते वर्तते। एवमेव तत्र कदाचित् भुजङ्गप्रयातस्य विषये उदाहरणं ददातु इति मम अध्यापकाः पृष्टवन्तः। न जाने न जाने न जाने न जाने इति तत्र मया उदाहरणं दत्तमस्ति। किं न जानामि इति लिखति, तत्र उदाहरणं दातुं न शक्यते वा इति उक्तवन्तः। पश्यन्तु, न जाने न जाने न जाने न जाने यकारचतुष्टयं यगणचतुष्टयं वर्तते। किरीटे निशीशो ललाटे हुताशो भुजे भोगिराजः गळे कालिमा च महादेवतुल्यं परं दैवमन्यं न जाने न जाने न जाने न जाने इति तावत् मया उक्तम्। एतादृक् चमत्कारयुक्ताः श्लोकाः स्मरणीयाः वर्तन्ते। एवमेव पेरडि प्रयोगः तावत् तत्र नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादात् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव इति तावत् गीतायां वर्तते। परन्तु तस्य पेरडि मया लिखितमस्ति। प्राप्तो मोहः स्मृतिर्नष्टा तत्प्रभावात् मया गुरो गतोऽस्मि स्थितसन्देहः
करिष्ये किं पुनर्वद इति तावत्। अतः तत्र एवं रीत्या पेरडि प्रयोगाः करणीयाः भवन्ति। तथैव आङ्ग्लभाषायां वेन्नुकु वादुब्रजन्टो दन्नुकु दट्टाकुटाकि अदर्स हाट्टुल हट्टिंपक ताहट्टक एस्केप अयि మూవాడు ఎక్స్పర్ట్ సుమి ఇది తావత్. ఎప్పటికి ఏది ప్రస్తుతం అప్పటిగా మాట్లాడి అన్యుల మనసులు నొప్పింపక తానవ్వక తప్పించుకు తిరుగువాడు ధన్యుడు సుమతి ఇది వర్తతే. తస్య ఆంగ్లభాషాయాం ఆంగ్ల సంస్కృత ఆంధ్రభాషయోః మేళనం కృత్వా వెన్నుకి వాటుబ్రజంటూ దెన్నుకి దట్టాకుటాకి అదర్సు హార్టులు హట్టింపక తాహట్టక ఎస్కేప్ అయి మూవాడు ఎక్స్పర్ట్ సుమి ఇది తావత్. కందస్య గమనం వర్తతే తత్ర. अतः एवं रीत्या प्रयोगाः करणीयाः. किमर्थमिति चेत् तत्र सख्यं विना तत्र विद्यायाः स्वाधीनता न भवति. अतः एवं रीत्या एवमेव धारणकौशलवृद्ध्यर्थं किं करणीयमिति चेत् केचन बहवः नैके उपायाः सन्ति. परन्तु यथा अस्माकं संस्कृते धारणकौशलवर्धनार्थम् उपायाः सन्ति तादृश उपायाः अन्यत्र न सन्ति. पर्सनालिटी डेवलप्मेण्ट् प्रोग्राम्स् मध्ये धारणकौशले तावत् ते शिक्षणं दास्यन्ति. तत्र विद्यमानाः तत्र 1तः 40 पर्यन्तं संख्याः तत्र स्वीकरणीयाः. स्वीकृत्य प्रतिसंख्यं तावत् एकैकं वस्तु अस्माकम् अत्यन्तं प्रियतमं वस्तु यत् वर्तते तस्य तावत् योजनं करणीयं. योजनं कृत्वा तत्र यदा एकमिति वदामः तत्र तस्य वस्तुनः स्मरणं भवेत् अस्माकं. तथा प्रथमः तत्र चेष्टाविशेषः भवेत्. अनन्तरं किं करणीयं, धारणवेलायां तत्र पुष्पक्षेपणम् अथवा घण्टावादनम् इत्यादिकं वर्तते. घण्टावादनसमये उदाहरणार्थम् आत्मा एकशब्देन तावत् योजितः अस्ति. तत्र प्रथमम् एकवारं घण्टानादः कृतः, मम आत्मा तुष्टः इति तावत् वदति एषः. तेन किं तत्र एकम् इति तावत् स्मरणं. तत्र सूर्यचन्द्रौ विराजेते इति तत्र द्विसङ्ख्यायाः. एवं रीत्या तावत् 40 संख्यापर्यन्तं 100 संख्यापर्यन्तमपि स्मर्तुं शक्यते अस्माभिः. तस्य अभ्यासस्य तावत् कौशल्यं यत् वर्तते तत्र वर्धयितुं शक्यते अनेन क्रमेण. एवं रीत्या नैकविधाः अंशाः वर्तन्ते. अन्ते तावत् एकम् उक्त्वा विरमामि. चमत्कारः, चमत्कारयुक्तश्लोकानां तत्र अभ्यासः करणीयः. उदाहरणार्थं यशोदां प्रति तत्र नाम लीलासुखग्रन्थे तत्र कृष्णः मातुः सकाशम् आगच्छति. कृष्णस्तावत् शिशुः वर्तते. मातः इति पृष्टवान्. किं यदुनाथ, यदुनाथ किमिति उक्तवती. देहि चषकम्, एकं चषकम् आवश्यकम् इत्युक्तवान्. तत्र एतत् आन्ध्रभाषायामपि विवृणोमि. మాతః అమ్మ అంటూ పిలిచాడు ఎవరు, కృష్ణుడు. పిలిస్తే కిం యదునాథ, చిన్న పిల్లవాడు అయినప్పటికీ యదువంశానికి రాజనే పిలుస్తోంది ఆ తల్లి. అందుకని ఏంట్రా నాన్న, ఏం యదునాథ, ఏం కావాలంది. దేహి చషకం, ఒక చిన్న గ్లాసు కావాలమ్మా అన్నాడు. కిం తేన, ఏం చేస్తావని అడిగింది. పాతుం పయః, పాలు తాగడానికి అన్నాడు. అంటే అప్పటికే చూసింది, ఉదయం నుంచి 12 సార్లు తాగాడు పాలు, పొట్ట ఎత్తుగా ఉంది. అందుకని పోస్ట్ పోన్ చేద్దాం అనుకున్నావిడ. అందుకని ఆవిడ ఏం చేసిందంటే తన్నాస్త్యద్య, ఇప్పుడు లేదురా అని చెప్పేసినంది. ఆయన వదులుతాడా, కదాస్తివా, ఎప్పుడుందని అడిగాడు. అంటే పోస్ట్ పోన్ చేసేద్దామని నిసి అంది, అంటే రాత్రి వేళ అంది. నిశా కావా, ఐ వాంట్ ద డెఫినేషన్ ఆఫ్ నిసి అని అడిగాడు అనమాట. అంటే అంధకారోదయ, ఎప్పుడు చీకటి పడితే అప్పుడు నిశి అంది. ఆమీల్యాక్షయుగం నిశాప్యుపగత, వెంటనే ఆ బాలుడు ఏం చేశాడంటే కళ్ళు మూసేసుకున్నాడు. కళ్ళు మూసుకుని అంధకారం ఎక్కడ చూసినా చీకటే. ఆమీల్యాక్షయుగం నిశాప్యుపగత దేహీతి మాతుర్ముహు, కాబట్టి అమ్మ ఇయ్యి అని వక్షోజాంసుక కర్షణోద్యతకర కృష్ణస్య పుష్ణాతు వహ. కాబట్టి ఆ తల్లి యొక్క ఆ కొంగుని పట్టుకుని గుంజుతూ ఈ పిల్లవాడు అడుగుతున్నట్టు, అమ్మ చీకటి పడిందే, చీకటి పడిందే, ఆ గ్లాస్ ఇవ్వే అని. అటువంటి ఆ బాలకృష్ణుని మృదువచనములు ఏవైతే ఉన్నాయో అవన్నీ మిమ్మల్ని అందరినీ రక్షించుగాక అని చెప్పేసి లీలాసుకుడు చెప్పాడు. కాబట్టి ఇలాంటి శ్లోకాలన్నీ 100,000 ఉన్నాయి. అవన్నీ కుక్షిగతాలు కావాలి.
బుద్ధిగతాలు మాత్రమే కాదు. అందుకని ఇక్కడ మణిపూర చక్రం ఉన్నది మనకి. అత్ర మణిపూర చక్ర విరాజతే మణిపూర చక్రస్తావత్ ఏతాదృక్ శ్లోక విశేషై యది నిక్షిప్తః వర్తతే సర్వేపి అవధానినః సహజతయా భవిష్యంతి. అతః ఇమం అవకాశం మह्यं దత్తవద్భ్యः तत्र कुलपतिभ्यः तथैव अस्माकं गुरुभ्यः एवमेव सम्पदानन्दमिश्रमहाभागेभ्यः सञ्चालकेभ्यः भवद्भ्यः सौहृदयेभ्यः भवद्भ्यः सर्वेभ्यः तत्र प्रणामान् वितीर्य विरमामि विस्तरात्. धन्यवादाः आचार्याः. इदानीं गुरवः निवेद्यन्ते अवधानकलायाः संरक्षणोपायाः एतस्मिन् विषये किञ्चित् स्वाभिप्रायं प्रकाशयन्तु. इदानीमेव लोके अवधानकला संरक्षिताय विद्यते. नाम अवधानं कीदृशं वर्तते इति चेत् स्वयम् उपाधिप्रणाल्यां वर्तते. नाम लोके यत्र यत्र साहित्यसभाः वर्तन्ते तत्र सदस्याः जानन्ति, अपि च ते अवधानिनः आह्वयन्ति, अवधानम् अपि कारयन्ति. परन्तु किं भवति, इतरराष्ट्रापेक्षया इतरभाषापेक्षया ये तेलुगुभाषायाम् अवधानं वर्तते तत् अतीव कलात्मकं वर्तते, वैदुष्यपूर्णं वर्तते, आकर्षकं वर्तते. अतः साहित्यज्ञाः एकवारं वा द्विः वा त्रिः वा अवधानं श्रोतुम् अवधानं कर्तुं च इच्छन्तः आन्ध्रराष्ट्रे बहुलाः वर्तन्ते. अतः किं करणीयं नाम एतत् सर्वमपि वस्तुतः अस्मासु नास्ति. अस्य विकासः, अस्य प्रचयः, अभिवृद्धिः अवधानिनां पक्षतः वर्तते. ये अवधानिनः वर्तन्ते ते किं कुर्वन्ति, सर्वत्र सर्वत्रापि तेषाम् आह्वानं भवति, ते गच्छन्ति तत्र अवधानं कुर्वन्ति. एवञ्च सर्वे जनाः अवधानेन आकृष्टाः भवन्ति. अतः अस्माकं वस्तुतः अस्माकं कार्यं किमपि नास्ति. वयं याचेन्द्रमहाभागान् वयं जानीमः, ते आगच्छन्ति, तान् सर्वेपि जानन्ति, एवम् एते कुर्वन्ति इति. अतः अहं चिन्तयामि अस्य विकासस्य कृते अस्माकं विश्वविद्यालये एतत् परिधिं स्वीकृत्य वयम् आलोचयामः. पुनः पुनः एतादृश्याः सभाः आयोजनीयाः भवन्ति. नाम अवधानमिति काचन कला विद्यते, अवधानस्य प्रकारः विधानम् एवं वर्तते इति जानन्ति चेत् तत्र सर्वे आकृष्टाः भवन्ति. अहमपि अवधानं कर्तुमिच्छामि इति इच्छा आदौ जायते. आदौ इच्छा भवति, ज्ञानं भवति, जानाति, इच्छति, यतते इति वर्तते. आदौ ज्ञानम् आवश्यकं भवति. सर्वे जानन्ति चेत् अवधानं तत्र आकर्षणं भवति. यदि चलनचित्रं वयं जानीमः, एकवारं पश्यामः चेत् तत्र रसास्वादः भवति इति तत्र वयं प्रवर्तामहे. एवमेव अवधानस्य ज्ञानम् आवश्यकं भवति. एतावत्पर्यन्तम् अस्मदीयविद्यालयेषु विश्वविद्यालयेपि बहवः जनाः अवधानं प्रति न जानन्ति. अतः आदौ किं करणीयं, सर्वेष्वपि विश्वविद्यालयेषु तत्र भाषा डिपार्ट्मेण्ट्स् वर्तन्ते, भाषाविभागाः, तत्र एतादृश अवधानानि आयोजनीयानि भवन्ति. तेन ते जानन्ति, तत्र छात्राः आकृष्टाः भवन्ति. तत्र ये सद्यः समर्थाः ते सद्यः अवधानं कुर्वन्ति. नाम केषाञ्चन सद्यः सामर्थ्यं वर्तते, सद्यसामर्थ्यं वर्तते. इदानीं भरतशर्मा वर्तते, तस्य अहं जानामि, यः 15 वर्षवयस्कः अपि अवधानं कृतवान्, किमपि पूर्वम् अपठित्वा. नाम तादृशसामर्थ्यं वर्तते. तस्य उत्थापनम् अस्माभिः करणीयम्. आदौ एतत्. अतः सर्वे यथा अवधानविद्या इति काचन विद्या वर्तते, तस्य प्रकारः एवं वर्तते इति सर्वे यथा जानीयुः, तथा अस्माभिः करणीयम् इति एतत् उक्त्वा अहं विरमामि. अत्यन्तम् अनुगृहीताः वयम्. इदानीम् अस्य सत्रस्य उपसंहारत्वेन
के प्रकल्पाः इदानीं निश्चेतुं शक्यन्ते। एवमेव प्रथमप्रकल्पे इदानीं यथा गुरुभिः उक्तं ज्ञानं जातम्, इच्छा जागर्ति, तर्हि तदर्थं कार्यशालादीनां योजनम्, अवधानकार्यशालादीनाम् आयोजनं कथञ्चित् भवेत् इत्येवं रीत्या अग्रिम सङ्कल्प निश्चयार्थम् उपसंहारवचनानि निवेदयन्तु इति अस्माकं कुलपतीन् अहं निवेदये। సదస్సుకు నమస్సులు. కాలాతీతం అవుతుంది. సాహితీ కళావేత్తలు భూమన్ గారు కూడా వచ్చారు, వారికి స్వాగతం. అలాగే యాచేంద్ర గారు కళా తపస్సులు, వారు రావడమే మాకెంతో ఆనందకరమైన విషయం. ఈ ప్రేక్షాగారం ఎంతో ధన్యమైంది మీ రాక చేత. ఈ కార్యక్రమంలో అంటే మేము అనుకున్నది, సంపదానంద మిశ్ర గారు ఒక ప్రాజెక్ట్ తీసుకున్నారు, అవధాన కళ, దాని మీద ఉండేటువంటి దాని యొక్క ప్రాసంగికత, అంటే ఇప్పుడు దాని యొక్క రిలవెన్స్ ఆఫ్ అవధాన కళ, దాని మీద ఆయన 20 ఏళ్ల క్రితం నుంచి శోధకార్యం చేశారు. నేను అనుకున్నది ఈ మన తెలుగు వాళ్ళదే ఈ అవధాన కళ అని ఎంతో గర్వంగా ఉండేవాడిని. నేను ఒకసారి చెప్పాను, అక్కడికి కొంతమంది భారతీయులు వెళ్ళినప్పుడు జైళ్ళు కూడా ఈ అవధాన కళ చేశారు. అది చూస్తే ఏంటి ఇక్కడ కూడా ఉందా అనుకున్నా. దాంట్లో చూసినట్టయితే ఇంకా ఉన్నాయి. దాంట్లోనే భూజావధానం, యంత్ర తాళావధానం, ఇవన్నీ కూడా దాంట్లో ఉన్నాయి. ఇవన్నీ మనకు రాకుండా మనకి ఎసెన్స్ వచ్చింది. అంటే మన తేట అంటాం కదా, ఈ తేట వచ్చింది తెలుగు. అంతేకాని తెలుగు తేట గీత అంటే అదే అర్థం. ఆ తేటతోటే వచ్చింది అని సాహిత్యంలోకి వెళ్ళింది. అంటే ఇందాక చెప్పినట్టుగా మెమరీ పవర్, స్మరణ శక్తి, సంకేతాక్షరం, ప్రజ్ఞ, ఈ రెండు దాటి మనం ప్రతిభలోకి వెళ్ళిపోయి దాంట్లో సాహిత్య అవధానాలు మనం చేసుకుంటూ ఉన్నాం. ఇందులో ఉండేటువంటి 8 అంశాల్లోనూ స్మరణకి, అంటే ఒకటి కవిత్వం రావడానికి 3 త్రిమూలికం అంటారు. త్రిమూలికం అంటే చక్కటి అధ్యయనం, అంటే లోకో వేద తథా అధ్యాత్మం, చక్కటి అధ్యయనం ఉండాలి. అలాగే లోకానుభవం ఉండాలి, చింతన ఉండాలి. అంటే బాణభట్టు ఇంత రాసేయడం అంటే ఆయన చదువుకుంటూ తల తిరుగుతూ ఉండేవాడు. శ్రీహర్షుడు ఏం చెప్పాడంటే, నాయన ఇలా ఇలా తిరుక్కు ఇక్కడ ఉండు అని చెప్పి చెప్తే ఆయన ఆ లోకానుభవంతో కాదంబరి అంత బాగా రాశాడు. అధ్యయనం కూడా ఉంది, చింతనం కూడా ఉండాలి. ఈ మరి చింతన శక్తి ఎక్కువైపోయింది. ఎక్కువ థింకర్ అయితే వాడు పెద్ద దార్శనికుడు అవుతాడు. లోకానుభవం ఎక్కడ ఉంటే మంచి వ్యవహర్త అవుతాడు. అధ్యయనం ఉన్నట్టయితే వాడు మహాపండితుడు అవుతాడు. ఈ 3 కలిస్తేనే కవి అవుతాడు. ఈ కవికి ఉండేటువంటి లక్షణాలు ఇవి. అందుకోసమే ఈ 3 ఉండేటువంటి దాంట్లో మన అవధాన కళలో ఈ 3 కూడా ఉన్నాయి. అధ్యయనం చేస్తేనే మన నిషిద్ధాక్షరం నుండి, దత్తపది అనండి, వ్యస్తాక్షరి అనండి అధ్యయనం ద్వారా వస్తాయి. ఇది ప్రతి వరకు సీమితంగా ఉంటుంది. ఇంకా ప్రతిభలోకి వెళితే ఆ సమస్య పూర్తిలో ఉండేటువంటి తలుకు బెలుకులన్నీ కూడా ప్రతిభలో ఉంటాయి. ఇంకా లోకానుభవంతో అప్రస్తుత ప్రసంగం చేస్తుంటే లోకానుభవంతో ఎన్నో సమాధానం చేస్తుంటారు. అంటే ఈ 3ంటికి పరాకాష్ఠ చెందిందే మన తెలుగు అవధానం. అంటే తెలుగులో కాకుండా ఇంతకుముందు మన మల్లినాథ సూరి గారి తాతగారు కూడా శతావధానం చేసినట్టుగా ఎక్కడో ఉందని ఈ చర్చలో తేలింది. వాళ్ళు రాసినట్టుగా మన గణేష్ అవధానం కూడా చెప్పారు. అంటే అక్కడ కూడా మన తెలుగు నుంచే ప్రారంభమైంది. ఆ తెలుగు నుంచి ప్రారంభమైంది. తిరుపతి వెంకట కవులు, కొప్పర కవులు, మిగిలినంతా వచ్చి ఇంతవరకు వచ్చింది. మన తిరుపతిలోనే సుమారు ఒక 10 మంది అవధానులు ఉన్నారు. వీళ్ళందరూ సంగమం చేద్దామని నేను అనుకున్నా. అంటే ఈ అవధాన సంగమం చేస్తే ఒక్కొక్క అవధానం గంట పెడితే 10 గంటలు పడుతుంది. ఒక అవధానాన్ని చాలా ఎంతో ఓపికగా చూడాలి అనే సమయంలో వీటిని స్మరణ శక్తిగా ఉండేటువంటి గీతావధానం, అంటే చదువుకున్న దాని మీద అవధానం, ముందు వెనుక, తర్వాత విలోమక్రమం, అలా గీత, భగవద్గీత, అమరకోశావధానం,
ఇలాగే మా యోగ దర్శనం కూడా ఉంది కాబట్టి యోగ సూత్రావధానం కూడా చేసి అటువంటివి 3 స్మరణ శక్తికి ప్రతీకగా ఉండేటువంటి 3 అవధానాలు. ప్రజ్ఞాశక్తిలో ఘంటావధానం అంటే సంకేతంగా, అలాగే తలావధానం, ఆ తర్వాత నేత్రావధానం, ఈ అవధానాలన్నీ కూడా పెట్టి చిత్రావధానం కూడా మీకు విశేషంగా మన తిరుపతికి గౌరవభూతమైనటువంటి సింగంపల్లి సత్యనారాయణ గారు చిత్రావధానంలో చాలా ఆరితేరినటువంటి వారు, నిన్న కూడా అది చేశారు. ఇవన్నీ కూడా వాళ్ళకి చూపించి ఇవన్నీ కూడా మన డాక్యుమెంటరీ చేసి మన ఎడ్యుకేషన్లో సంస్కృతి అంటే కల్చరల్ మినిస్ట్రీకి పెట్టుకున్నట్టయితే ఇక్కడ పరిరక్షించేటువంటి అవకాశం వస్తుంది అనే అభిప్రాయంతో మేము ఇక్కడ పెట్టి ఈ పరిచర్చ కూడా అలాగే చేసింది. ఒకసారి మన ప్యానల్ డిస్కషన్స్లో ఇవి చేసుకున్నాం, ఇవి జరిగింది, దీనికి ఇంత కావాలి, దీన్ని మీరు ఇలా పోషించాలి, ఇంటర్న్షిప్ ఇవ్వాలి, ఇన్ని అవధానాలు నిర్వహించాలి. ఇలా విడగొట్టినప్పుడు ఒక్కొక్కటి చెప్పిన సంకేత అవధానాలన్నీ ఒక చోట, స్మృతి అవధానాలన్నీ ఒక చోట, అలాగే కళావధానాలన్నీ ఒక చోట, సాహిత్య అవధానం ఒక చోట, ఇలా 4 వరుసగా సిరీస్ మేము పెట్టుకుందాం అని చెప్పి వారితో అంటే వారు కూడా అంగీకరించారు. అంటే రిషిహడ్ విశ్వవిద్యాలయం నుంచి వచ్చారు హర్యానా, ఒకవేళ అక్కడ పెట్టుకుంటాం, కొన్ని ఇక్కడ పెట్టుకుంటాం, ఈ 2 మ్యూచువల్ దీంట్లో ఎంఓయూ చేసుకుని చేసేటువంటి ఇది. అంటే ఇప్పుడు ఒక చిన్న విషయం చెప్పి నేను समाप्तम చేస్తా. आपको भी कुछ मुझे मेरा राय समझना चाहिए क्योंकि आज बड़े लोग आए इसलिए मैंने अभी जो नई शिक्षा नीति में, न्यू एजुकेशन पॉलिसी में मैंने पहले जो है 10+2+3 इस तरह का होता था. अभी क्या किया 4+3+3+4 एवं आगत इत्युक्ते नर्सरी यूकेजी एलकेजी यूकेजी फर्स्ट क्लास तक एक है. उसी को कहते हैं कि फाउंडेशन स्टेज. इस फाउंडेशन स्टेज के लिए आईटेप एक आया है, అంటే इंटीग्रेटेड ट्रेनिंग सेंटर एजुकेशन पॉलिसी, उसी में हमारा आ गया. और दूसरा जो है फाउंडेशन के बाद प्रिपरेटरी स्टेज है, मतलब उसमें 3, 4, 5 कक्षाएं हैं. उसके बाद मिडिल स्कूल है 6, 7, 8 ये है. उसके बाद सेकेंडरी है 10th, 11th, 12th, 9th, 10th, 11th, 12th. मैंने यहाँ तक हम मैंने अभी ये करना चाहते हैं. जैसे आपने कहा कि माता की मिलनाद दे ही चषकों, वो चित्र तो यहाँ बनाया, बस चित्र के माध्यम से श्लोक उनको बताएंगे. और इसी तरह का आपने कहा कि जैसे छंदों का धारणा करें. मैंने आपने कहा कि कुछ पदों को ऐसा करके मणिप्रवाल शैली में जैसे तत्र सडौ नटंच वेरिवेल वाटर समानीयता सर्दुल विकृत में इस तरह का भी हो सकते हैं. कुछ तो ऐसे जो अनुष्टुप पाद हो जाए तो वो अपने आप कर सकते हैं. तब साइट में डिलाइट चांत स्काइट नपश्चत क्वाइट रेटेड फ्लाइट फुल मून विना नाइट फुल मून विना नाइट किला जास्मन बैट किला मून तश्च कुंदतश्च तदवदनम ब्रेट किला ब्राट फूल तबकृते लास्ट टाइम मिस किस. इस तरह का जो है ऐसा भी ये कर सकते हैं. इन्होंने कई भाषा में हमारे साहब మా దగ్గర 22 భాషలు నేర్చుకునేటువంటి పిల్లలు ఉన్నారు. जी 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 मैंने अभी 30 तारीख को मैंने यहाँ जो बहुभाषा कवि सम्मेलन मैंने 22 भाषाओं का कवि सम्मेलन अपने छात्रों से करा रहे. मैंने कई आए थे, उनका अनुवाद के साथ हम कराएंगे इसी 30 को. मैंने ये इस तरह का हम सोचें तो ये हो सकता है. जैसे जो पहला जो है मैंने फाउंडेशन में सारे जो निघंटु है और कुछ इस तरह का वाक्य है मैंने उसमें दिया ना
कात्वम बाले, ऐसा कहेंगे तो कात्वम बाले कांचन माला कस्याह पुत्री कनकलताया किंते पत्रम किंते हस्ते ताली पत्रम काबा रेखा काका गागा। इस तरह का जो है, ऐसे आपने इस तरह का जो बाल का जितने गीत आपने लिखा है उसको सुनाएंगे तो उससे कुछ ये हो सकता है इस स्टेज में, मैंने उसमें ग्रास्पिंग बहुत ज़्यादा होता है। अब उसके बाद जैसे आपने कहा कि जो छोटे छोटे गुलु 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 टन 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 टन, ये जो इसे इसमें लाना चाहिए। उसके बाद दत्तपदी इस तरह का लया में और संकेत में दे करके, साहब कल जो है हम तो 8 भाषाओं का जो जानकारी नहीं है वो घंटावधान में उन्होंने सुनाया। इतने छात्र जो तमिल हो, हरियाणवी हो या बंगाली हो, एक पद जो है इनको दिया, तुरंत ये करके दिया, ये तो बता रही है। और नेत्रावधान में भी वैसे ही किया। मैं इस तरह का भी हम कराना चाहते हैं। मैंने इसके बारे में और एक वर्कशॉप कार्यशाला हो, इसी दृष्टि से किस समय कितना करना चाहिए, या शुरू से करें या तो हमारे अवधान से शुरू करें। मैंने हमारा तो पीक तक चला गया, क्योंकि तेलुगु भाषा का जो अवधान है वो साहित्य तक चला गया और प्रज्ञा से प्रतिभा तक गई। मैंने उससे पहले जो सोपान हमें करना चाहिए, पूरे भारत का ये अवधान कला होना चाहिए, क्योंकि ये डेमोक्रेसी है, सभी लोगों का किताबी विद्याएं जानना चाहिए। मैंने इस तरह करने के लिए हमारे प्रोफेसर साहब और वीसी साहब भी आए हैं, मैंने ये सारे नीलाभ जी, वो मैंने इसीलिए आए कि अपने विश्वविद्यालय में कैसे इसको चलाएं, और इसलिए हम एक प्रतिवेदन करेंगे, इसका पूरा हम वहाँ भेजेंगे। मैंने सांस्कृतिक मंत्रालय के बारे में अभी तक गिना है कि इसी अवधान प्रक्रिया में 200 कलाएं हैं। 200 कलाओं को अभी जो पहचान हो, उसका एक पीठ हो, उसकी एक मंत्रालय का एक माने सेल हो, उसी से हम करेंगे तो आप सबके सहयोग से हम आगे ले चलेंगे। और एक अवधान का भी एक विभाग हम खोलेंगे, या तो इंटरडिसिप्लिनरी के रूप में। यही जो पारित किया, आप सबके अनुमोदन से हम इसको जो प्रतिवेदन और सांस्कृतिक मंत्रालय को भेजेंगे, आप उसका प्रतिनिधित्व करेंगे। मैं आपसे विनम्र निवेदन करता हूँ, इस परिचर्चा में जितने लोग भाग लिए, ऐसे ऐसे अच्छे जो है जो विचार प्रस्तुत हुए, हम इसको पारित करेंगे, वहाँ भेजेंगे, अनुसरण करेंगे। क्योंकि संस्कृति मंत्रालय के जो सारे जो है वहाँ के हमारे, आप जानते हैं, उमा नंदूरी मनोह आविड सेक्रेटरी ఆవిడని చేస్తే అన్నారు. అలాగే మనకి ఉన్నవాళ్ళు ఉన్నారండి, బాగా చేస్తారు. దానికి ప్రత్యేకంగా మన తెలుగుదేశం ముందుకు ఉండాలి అని అభిప్రాయంతో మీ అందరికీ కూడా స్వాగతం చెబుతూ యాచేంద్ర గారి యొక్క మన సంగీతం కళని మనం ఆస్వాదిద్దాం. నమస్కారం. इसमें एक मैं निवेदन करना चाहता हूँ आपको सर महोदय, कुलपति महोदय जी को मैं एक निवेदन करना चाहता हूँ कि जैसे आंध्र भाषा में, तेलुगु भाषा में बहुत सारे ऐसे ग्रंथ अवधान को लेकर है, आंध्रम अवधान प्रक्रिया जैसे करके मैं जब रिसर्च कर रहा था कि अवधान के इतिहास को देखे कि कैसे है, प्रक्रिया क्या है, कैसे होता है, किस प्रकार की कविता का निर्माण होता है, तो बहुत सारे ऐसे ग्रंथ तेलुगु भाषा में है जो सीमित रह गया तेलुगु तक, आंध्र लोग तक। तो इसका अगर अनुवाद संस्कृत में विद्यापीठ की तरफ से किया जाए तो ये अवधान संगम प्रक्रिया में 1-2 किताब अगले जब हम अवधान संगम 2 करेंगे तो उसमें हम अगर उन्मोचन कर सकते हैं इस अनुवाद को लेकर, तो ये भी एक सफल प्रक्रिया होगा। दूसरा है, जैसे सर ने छंद के बारे में, मणिप्रवाल के बारे में बताया। आजकल जो वार्तावली है, वार्तावली में बहुत सारे जो फिल्म गानों को संस्कृत में करते हैं, तो उसमें एक जो समस्या मैं देखता हूँ
कि जिस सुर में है उसी सुर में गीत को लिखते हैं। उससे क्या होता है कि लघु गुरु जो प्रक्रिया है वो नष्ट हो जाता है। तो इससे मेरा निवेदन सबको है कि आप छंद में लिखें। और मुझे विश्वास करिए, मेरा और एक छंद को लेकर एक अभिनव प्रयोग में करता हूँ कि छंद में आप अगर लिखते हैं, दुनिया में कोई भी सुर हो, जो सुर आपको अच्छा लगता है वो सुर छंद में फिट हो जाता है। क्योंकि जो जो गीत आज तक अमर हो गया है वो संस्कृत छंद है उसके पीछे। कैसे, मैं आपको एक उदाहरण देकर इसको समापन करेंगे। तो इसमें जैसे आपने गाना सुना होगा कि आए हो मेरी जिंदगी में तुम बहार बन के, ये हिंदी गाना है। एवं फिल्मों में चलचित्र गाना बहुत है, पर इसमें जो टाइमिंग है हर गाने में, जो गाना अपील करता है, जो सुर अपील करता है, उसमें जो टाइमिंग है वो टाइमिंग को हम देखेंगे तो वो संस्कृत छंद में ही है। ये मैं प्रमाणित करता हूँ बहुत सारे। जैसे ये वाला जो है इसमें आपका पंचचामर छंद है। पंचचामर, तो पंचचामर छंद में लिखा हुआ कोई भी श्लोक आप इस सुर में बिना लघु गुरु को त्यागे उसको आप गा सकते हैं। जैसे भजे व्रजे कमंडनम समस्त पाप खंडनम सुपिच्छ गुच्छ मस्तकम सुनाद वेणु हस्तकम। तो एवं प्रकार है ना। फिर अब देखिए जो है पंचचामर छंद हो, तुणक हो, भुजंग प्रयात हो। भुजंग प्रयात हो छोटी सी आशा, गाना चिन्ह चिन्ह आशे ए.आर. रहमान का, ये भुजंग प्रयात है। न तातो न माता न बंधुर न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न विद्या न वृत्तिर्ममैव गतिस्त्वं त्वमेका भवानी न तातो न मा। तो ऐसे करके 100 गानों का स्कैनिंग मैंने किया। और जो भी गाना आप बोलिए हिंदी में, तेलुगु में, तमिल में, तो उसके पीछे संस्कृत छंद क्या है वो हम निरूपित कर सकते हैं। आप भी कर सकते हो अगर टाइमिंग को देखते हैं। इसीलिए छंदोबद्ध रचना होए तो हम उसको और भी लघु गुरु, बिना लघु गुरु को मतलब के साथ कॉम्प्रोमाइज करके हम अच्छी तरह से उसका प्रचार प्रसार कर सकते हैं। ये भी एक निवेदन है छंद के दृष्टि से। धन्यवादाः निवेद्यन्ते सर्वेषां कृते। अत्यन्तं स्वादुपूर्णः सारपूर्णः अयं चर्चाविशेषः अत्र सम्पन्नः। एतदर्थं सर्वेषां तत्र सभ्यानाम् अपि अहं धन्यवादान् वितनोमि। सर्वेषाम् आगतानां विदुषां सम्माननार्थम् अहं वैष्णवी महोदयां निवेदयामि। आगतानाम् अतिथीनां सम्माननार्थम् अहं सम्प्रार्थये अस्य विश्वविद्यालयस्य कुलपतिवर्यान् आचार्यान् गुल्लपल्ली श्री रामकृष्णमूर्ति महोदयान्, तत्र राष्ट्रपतिपुरस्कार तत्र राष्ट्रपतिपुरस्कारभाजः अस्माकं सर्वेषां गुरूणां गुरवः आचार्याः के रामसूर्यनारायण महोदयाः एतावत्पर्यन्तम् अस्माभिः सह समवेताः, तेषां सम्माननं कुर्वन्तु इति आचार्यान् सम्प्रार्थये। अत्र वैदिकविश्वविद्यालयतः तत्रस्थ कुलपतिवर्याः आचार्याः राणी सदाशिवमूर्तिमहोदयाः समागताः, अतः तेषामपि सम्माननं कुर्वन्तु इति अस्मत् कुलपतिवर्यान् आचार्यान् सम्प्रार्थये। एवमेव अस्य अवधानसङ्गमस्य आयोजकाः सेण्टर् फॉर ह्यूमन् साइंसेस् ऋषिहुड् विश्वविद्यालयतः तत्रस्थ निदेशकाः आचार्याः सम्पदानन्दमिश्रवर्याः अपि अस्मिन्नेव चर्चासत्रे समागताः, तेषामपि सम्माननं कुर्वन्तु इति आचार्यान् सम्प्रार्थये। अस्य सत्रस्य सञ्चालकाः भवन्ति अद्वैत वेदान्त विभागस्य आचार्याः आचार्य के सतीश महोदयाः, तेषामपि सम्माननं कुर्वन्तु इति आचार्यान् सम्प्रार्थये।
एवमेव अस्य अवधानसङ्गमस्य कारणीभूताः आयोजकाश्च भवन्ति अस्मत् विश्वविद्यालयस्य कुलपतयः आचार्याः GSR कृष्णमूर्तिवर्याः। तेषां सम्माननं तेषां गुरुभिः एते भवन्ति भूमन्न महोदयाः, सेवानिवृत्ताः आचार्याः भवन्ति। तेषामपि सम्माननं सम्प्रति जायमानमस्ति। एतेन चर्चासत्रमिदं सम्पन्नं भवति। अग्रिमसत्रस्य आरम्भः 5 निमेषेषु अस्माभिः क्रियते। ये च विदुषाः अत्र समागताः तेषां सर्वेषां कृते हार्दं धन्यवादं वितीर्य विरमामि। धन्यवादाः, नमस्कारः।